महोदय, केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्राक्तन यत् स्वरूपम् आसीत् राष्ट्रीयसंस्कृतसंस्थानं, तत्र भवन्तः कुलपतिरूपेण कार्यं कृतवन्तः। अन्यसंस्थासु अपि भवद्भिः कार्यं कृतम्। अन्यत्र अन्ये ये संस्कृतविश्वविद्यालयाः सन्ति ते अपि भवद्भिः स्वजीवने परिलक्षिताः, दृष्टाः। इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयस्य अन्यसंस्थाभ्यः किं वैलक्षण्यम् अनुभवति भवान् इति अस्माकं प्रश्नः। केन्द्रीयसंस्कृतविश्वविद्यालयः यः वर्तते तस्य असाधारणत्वं वर्तते इति तत्र कापि संशयतिर्नास्ति। यतोहि समग्रेपि संसारे एतादृशी संस्कृतविषयिणी संस्था अपरा नास्ति। यदा अहं कुलपतित्वेन तत्र कार्यभारं गृहीतवान् ततः परमेव प्रायशः अन्येद्युरेव मया एतद् वाक्यं कुत्रापि तत्र स्वकीये प्रचारतन्त्रे लेखापितं यत् इट् इस् दि बिगेस्ट् संस्कृत यूनिवर्सिटी आफ् दि वर्ल्ड्। एतत् तैः नैव उद्घोष्यते। स्वकीयायाः संस्थायाः परिचये अस्माभिः तथा विस्तारः करणीयः यत् सम्यक् परिचयः तस्याः संस्थायाः स्यात्। संसारे संस्कृतविश्वविद्यालयाः अन्येपि सन्ति। नेपालदेशे संस्कृतविश्वविद्यालयः वर्तते। अस्माकं देशेपि तदानीन्तने काले 14-15 वा संस्कृतविश्वविद्यालयाः आसन्। तो एतेषु सर्वेषु विश्वविद्यालयेषु बृहत्तमः संस्कृतविश्वविद्यालयः अयं वर्तते। तर्हि किमर्थं न कथयामः यत् इट् इस् दि बिगेस्ट् यूनिवर्सिटी आफ् दि वर्ल्ड्, बिगेस्ट् संस्कृत यूनिवर्सिटी आफ् दि वर्ल्ड् इति अस्माभिः संसारस्य जगतः बृहत्तमः संस्कृतविश्वविद्यालयः इति अस्माभिः कथनीयं। तो न केवलं बृहत्तमत्वं किन्तु बहु परिसरीयः अयं विश्वविद्यालयः वर्तते। अन्ये विश्वविद्यालयाः प्रायः बहु परिसरीयाः न सन्ति। एतदस्याः संस्थायाः अत्यन्तमेव विलक्षणं स्वरूपं वर्तते यत् समग्रेपि भारते देशे तदानीन्तने काले 10 परिसराः आसन्, इदानीं 12 वा ततोप्यधिकाः वा परिसराः सन्ति। राष्ट्रियं स्वरूपम् अस्याः संस्थायाः यादृशं वर्तते नानापरिसरेषु। राष्ट्रस्य एकत्वं यथा इयं संस्था सम्पादयति, वैविध्ये एकत्वं यथा रक्षति व एकत्वे च वैविध्यं यथा प्रकटीकरोति, एतादृशं वैलक्षण्यम् अन्येषां संस्कृतविश्वविद्यालयानां न वर्तते। अन्यत् चेत् मया अनुभूतं यद् अत्र विद्यापरम्परा अत्यन्तमेव साभिनिवेशं रक्षते। तस्य कारणं वर्तते यतोहि ये परिसराः तत्र पूर्वं विद्यापीठाः आसन्। विद्यापीठाः यदा आसन् ततः पूर्वं तत्र संस्कृतगुरुकुलानि पाठशालाः वा आसन्। संस्कृतपाठशालाः विद्यापीठत्वेन उन्नामिताः, विद्यापीठाश्च विश्वविद्यालयपरिसरत्वेन उन्नामिताः। अत एव पाठशालासु गुरुकुलेषु अध्यापनस्य या परम्परा आसीत् सा परम्परा अस्य संस्कृतविश्वविद्यालयस्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरेषु जागर्ति इति मया अनुभूतं। यतोहि अन्येषु विश्वविद्यालयेषु प्रायशः भवति यत् अध्यापकाः तथा साभिनिवेशम् अध्यापने दत्तचित्ताः न भवन्ति इति मया प्रत्यक्षम् अवलोकितं। क्वचित् तु संस्कृतसंस्थासु संस्कृतविश्वविद्यालयेषु अध्यापकाः कर्मकाण्डसम्पादने, पूजादिकरणे, सत्यनारायणकथा वाचनेपि ते पण्डिताः अधिकां रुचिं गृह्णन्ति इति मया दृष्टं। किन्तु अस्मिन् संस्कृतविश्वविद्यालये अस्य परिसरेषु अध्यापकाः, केचन अध्यापकाः मया तथा विधा दृष्टाः ये 6 होरापर्यन्तं 5 होरापर्यन्तम् अनवरतम् अध्यापयन्ति। तेषाम् एतादृशम् अत्यन्तमेव स्मरणीयं त्यागमयं जीवनं वर्तते विद्यायै। एतादृशी परम्परा तैः स्वगुरुभ्यः अधिगृहीता। यतोहि तेषां गुरुः तादृशाः आसन्। तु काशीतः अध्ययनं विधाय संस्कृतपाठशालासु अध्ययनं विधाय ये केचन अध्यापकाः अत्र नियोजिताः सन्ति, तेषां संस्काराः तादृशाः सन्ति यत् अस्माकं गुरुभिः यथा वयम् अध्यापिताः आदिवसं केचन गुरवः अध्यापयन्ति, अनवरतम् अध्यापयन्ति, तेषां समग्रं जीवनमेव अध्यापने व्यतीयते। सा परम्परा तैः अत्र क्वचित् रक्षिता। तो सा परम्परा अस्माभिः रक्षणीया। एतद् वैलक्षण्यम् अस्य विश्वविद्यालयस्य वर्तते। किन्तु अपरं वैलक्षण्यम् अस्य विश्वविद्यालयस्य यद् वर्तते, यद् अधिकतरम् इदानीं स्फुटति, यद् नवीनानां साधनानां, नवीनानाम् उपकरणानां, नवीनानां ज्ञानविज्ञान क्षेत्राणां
अत्र सङ्ग्रहः विधीयते, तेषु प्रसारः भवति अस्य विश्वविद्यालयस्य। इदानीं च भूमण्डलीयः प्रसारः अस्य विश्वविद्यालयस्य भवति इति अस्य विश्वविद्यालयस्य असाधारणं वैशिष्ट्यं भारतीयशिक्षणसंस्थासु विशिष्य संस्कृतविश्वविद्यालयेषु वर्तते इति अत्र कापि नास्ति संशीतिः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिरूपेण तत्र भवतः कार्यकालस्य कः अनुभवः? केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिरूपेण मया बहु शिक्षितम् इत्येव अहं वक्तुं शक्नोमि। यद् कथं प्रशासनं चालनीयम्, एकं वाक्यम् अहं स्मरामि, केनचित् उक्तं यद् पञ्जिका स्वयमेव शिक्षयति, एतद् मया अवधारितं। पञ्जिका अवलोकनीया, पञ्जिका स्वयमेव वदति यत् किं करणीयं, पञ्जिकाम् अवलोक्य अन्ततः यत् किमपि मया तत्र निर्णयः देयः, तत् समग्रां पञ्जिकां यदि पठामि तर्हि पञ्जिका वदति यत् एतत् करणीयं। मया कदापि स्खलनं न कृतं। पञ्जिकानां निस्सारणे, पञ्जिकानां तत्र सम्पादने, फैल् वर्क् कार्ये क्वचिदपि स्खलनं न जातम्। अहं क्वचिदपि नैव निबद्धः। ऐ वास् नाट् ट्रेप्ड् एनिवेर्। कस्मिन्नपि प्रकरणे स्खलनं मम तथा न जातं। यतोहि पञ्जिका पठित्वा एव अन्तिमं निर्णयं ददामि। यदि किमपि तत्र न्यूनता वर्तते तर्हि पुनः पञ्जिकां परावर्तयामि इति। प्रशासनं कथं चालनीयं, कथं करणीयम् इति मया तत् शिक्षितं। स्वतेव आसन्दिकाया भवति, सापि स्वयमेव शिक्षयति यत् कथं व्यवहरणीयं, तथा मया व्यवहारः कृतः इति। बहु मया व्यावहारिकं ज्ञानं तत्र लब्धं। तत्र नाना अनुभवाः मया प्राप्ताः। समग्रेपि राष्ट्रे बहुशः पर्यटितं, नाना परिसरेषु बहुधा गतं। प्रतिसप्ताहमेव कस्मिंश्चित् परिसरे गन्तव्यं भवति। कानिचित् स्थानानि अत्यन्तमेव रमणीयानि सन्ति, यथा शृङ्गेरी वर्तते, गुरुवायूर् परिसरः वर्तते। तत् सर्वं दर्शनम् आनन्दः अनुभूयते। संस्कृतपण्डितैः सह संवादं विधाय आनन्दः अनुभूयते। अत्यन्तमेव आनन्दमयः मम कालः आसीत्। मया तत्र तथा किमपि काठिन्यं न लब्धं, यत्किमपि न प्राप्तं। यत्किमपि काठिन्यमासीत् तत् साध्यवसायं मया सम्मुखीकृतं, तस्य निराकरणं कृतम् इत्येव वक्तुं शक्यते। नाना नवीना योजना मया तत्र प्रचालिता। ताः सर्वाः प्रायशः ज्ञायन्ते। यत् किञ्चित् नवीनमपि मया तत्र कृतं, नवीना परिकल्पना अपि कृता कुलपतित्वेन। अद्यत्वे केन्द्रीयसंस्कृतविश्वविद्यालयः वैश्विकस्तरे ख्यातिं प्राप्नोत् अस्ति। इदानीं पूर्वं यदा राष्ट्रीयसंस्कृतसंस्थानरूपेण एषः विश्वविद्यालयः समारब्धः, एवं ज्येष्ठाः कथयन्ति एकस्मिन् मन्त्रालयस्य भवने एकस्मिन् द्विचक्रिका स्टेण्ड् मध्ये एतद् आरब्धमासीत्। अद्य विशालं स्वरूपम् एतस्य विश्वविद्यालयस्य दृश्यते। एतस्याः विकासयात्रायाः किं वैशिष्ट्यं भवन्तः पश्यन्ति? एतत् सर्वं दर्शं महान् प्रमोदः मया अनुभूयते। यद् एतावान् विकासः अस्याः संस्थायाः सञ्जायते, अस्य नवीनाः परिसराः इदानीम् उद्घाटिताः सन्ति। भवनानां निर्माणं भवति, नवीनभवनानां निर्माणं भवति, नवीनाः विभागाः उद्घाट्यन्ते। मम या परिकल्पना आसीत् यत् नाट्यशास्त्रस्य तत्र केन्द्रं भवतु भूपालपरिसरे। प्रतिपरिसरं मया किञ्चित् विशिष्टं केन्द्रं भवतु इति परिकल्पना कृता। क्वचित् महिलाध्ययनकेन्द्रं भवतु, क्वचित् व्यावसायिकाध्ययनकेन्द्रं भवतु, क्वचित् शैवशास्त्राध्ययनकेन्द्रं भवतु। यतोहि अस्माकं विश्वविद्यालयस्य इयं सीमा अपि आसीत् यत् अध्यापनम् अत्र भवति पारम्परिकरीत्या, किन्तु नवीनानाम् अनुसन्धानानां तथा अत्र ग्रहणं न भवति। अनुसन्धाने काचन न्यूनता, दुर्बलता च प्रतीयते स्म। अत एव प्रत्येकं परिसरे किञ्चित् विशिष्टं रिसर्च् सेण्टर् भवतु, अनुसन्धानकेन्द्रं भवतु। केवलं भूपालस्यैव कृते मया कृतम् इति तु न। क्वचित् जनाः कथयन्ति यत् भूपालस्य कृते मया बहु कृतम्। एतत् तु न सत्यं। यतोहि भूपाले ये प्राचार्याः आसन् ते यत्किमपि मया प्रस्तावितं, यद् द्रव्यं प्रेषितं, तस्य सम्यक् उपयोगः तैः कृतः। किन्तु अन्येभ्योऽपि परिसरे मया तथा परियोजनाः परिकल्पिताः, प्रदत्ता, द्रव्यमपि दत्तं। तैः क्वचित् उपयुक्तं
उपयोगः कृतः, क्वचित् क्वचित् तथा उपयोगः न कृतः, किन्तु नवीनं किमपि प्रत्येकं परिसरे किमपि केन्द्रं भवेत्, अनुसन्धानदिक् तत्र नवीना भवेत् इति एतादृशी व्यवस्था कृता। इदानीं सा प्रवृत्तिः समधिकतरं प्रतिफलति, विकासं प्राप्नोति इति अवलोक्य अहं तुष्यामि। यतोहि नाट्यशास्त्रकेन्द्रं तदानीं यत् स्थापितं भोपालकेन्द्रे, इदानीं तत्र अध्ययनविभागः सम्पूर्णः अध्ययनविभागः वर्तते। अत्र स्नातकोत्तरस्तरे च नाट्यशास्त्रस्य अध्यापनं भवति। अत्र नाटकानां समधिकतरं प्रयोगः भवति, संस्कृतरूपकाणां समधिकप्रयोगः भवति। एतत् सर्वं नवीनं यत् किमपि सञ्जातम्, एतत् सर्वं विकासस्य लक्षणं वर्तते। मम कार्यकाले यद्यत् किमपि कृतं तत्सर्वम् इदानीं ये कुलपतिमहोदयाः सन्ति तेषां या सङ्कल्पशीलता वर्तते, तेषां ये स्वप्नाः वर्तन्ते, ते तान् चरितार्थतां नयन्तः समधिकतरं विकासम् अस्य विश्वविद्यालयस्य कुर्वन्ति इति अवलोक्य अस्माकं प्रमोदः भवति मनसि इत्येव वक्तुं शक्नोमि। मुक्तस्वाध्यायपीठम् इत्यपि भवतां कल्पना आसीत्। तर्हि मुक्तस्वाध्यायपीठस्य विकासः भवति। प्रायः एतस्मिन् वर्षे 26 देशेभ्यः तत्र छात्राः पञ्जीकृताः सन्ति। इदानीम् अग्रे अस्माकं विश्वविद्यालयस्य एतादृश सर्वेषु सन्दर्भेषु कीदृशी कार्ययोजना भवेत्? मुक्तस्वाध्यायपीठस्य विकासः समधिकतरं करणीयः। विदेशेषु समधिकतरम् अस्य केन्द्राणि स्युः इति अपेक्षते इदानीं। यतोहि इयं या दिक् वर्तते सा संस्कृतस्य विकासाय अतिमहत् उपयुज्येत। यतोहि मया प्रत्यक्षम् अनुभूतं यद् अस्माकं ये नियमिताः छात्राः सन्ति ते यावन् लाभान्विता भवन्ति अध्यापनेन, ततोप्यधिकतरं संस्कृतस्य लाभः स्यात् यदि मुक्तस्वाध्यायपीठे ये अधीयानाः भवन्ति ते ज्ञानस्य प्रसारं यथा कुर्वन्ति, ते यथा लाभान्विताः भवन्ति, तथा लाभान्विता कदाचित् क्वचित् नियमिताश्छात्राः अपि न भवन्ति। यतोहि मुक्तस्वाध्यायपीठे स्वरुच्या एव प्रवेशं गृह्णन्ति। क्वचित् काचन गृहिणी वर्तते, सा BA कक्षां यावत् अध्ययनं संस्कृतस्य कृतवती, तदनन्तरं 25 वर्षाणाम् अन्तरालः सञ्जातः, तस्याः पुत्र्यः विवाहिताः सञ्जाताः, वयस्काः सञ्जाताः। इदानीं तस्याः मनसि इदानीं लिप्सा जागर्ति, इच्छा जागर्ति यत् संस्कृतस्य मम अध्ययनं यत् त्रुटितं तत् पुनः संस्कृतस्य अध्ययनं करोमि। तो एतादृशी या रुचिर्वर्तते तया रुच्या ये जनाः संस्कृतस्य अध्ययनं कर्तुम् आगच्छन्ति, क्वचित् प्रशासनिकः अधिकारी वर्तते, IS अधिकारी वर्तते, क्वचित् वणिक् वर्तते, एतादृशाः जनाः संस्कृतस्य अध्ययनं कर्तुम् आगच्छन्ति। तो अन्येषु क्षेत्रेषु व्यापृताः जनाः संस्कृतेन युज्यन्ते, संस्कृतज्ञानेन युज्यन्ते। एतादृशः यः प्रसारः भवति तेन कदाचित् समग्रेपि देशे संस्कृतशास्त्राणां प्रसारः स्यात्। अनन्तरं च समग्रेपि संसारे संस्कृतशास्त्राणां प्रसारः स्यात् इति काचन महती दिक् अनेन मुक्तस्वाध्यायपीठस्य उपक्रमेण उन्मीलिता वर्तते। तस्याः दिशः समधिकतरम् अस्माभिः प्रसारः करणीयः। अन्येषुपि देशेषु यावत्सु देशेषु येषु देशेषु मुक्तस्वाध्यायपीठस्य केन्द्राणि न सन्ति तेषु उद्घाटनीयानि इति साम्प्रतिके समये कुलपतिभिः यः उद्यमः क्रियते तस्य अहम् अभिनन्दनं करोमि। समधिकतरम् अयम् उद्यमः वर्धताम् इति अहम् आशासे। केन्द्रीय संस्कृतविश्वविद्यालयस्य कश्चन प्रकाशनानुभागः अस्ति। कस्यापि विश्वविद्यालयस्य गौरवं तस्य प्रकाशनेन भवति। इदानीम् एतस्य विश्वविद्यालयस्य प्रकाशनानुभागस्य कृते भवतां कः सन्देशः? कीदृशाः ग्रन्थाः प्रकाशनीयाः, का प्रकाशननीतिः स्यात् इति? संस्कृतप्रकाशनस्यापि अतिमहती परम्परा, अत्यन्तमेव गौरवशालिनी परम्परा राष्ट्रीयसंस्कृतसंस्थानस्य, तदनन्तरं च अस्माकं यः केन्द्रीयसंस्कृतविश्वविद्यालयः वर्तते तस्य वर्धमाना वर्तते। तत्र नानाभारतीयभाषासु ये अत्यन्तमेव उपादेयाः ग्रन्थाः, गौरवग्रन्थाः सन्ति तेषाम् अनुवादाः संस्कृते भवेयुः इति आवश्यकता जागर्ति। विशिष्य विज्ञानग्रन्थाः ये सन्ति तेषां सुबोधाः अनुवादाः संस्कृतछात्राणां कृते यदि सुलभाः विधीयेरन् तर्हि
संस्कृतशिक्षायाः कृते संस्कृतछात्राणां कृते अतिमहद् उपकारकं स्यात्। किम् अहम् अवलोकयामि यत् संस्कृतछात्राणां मानसिकं जगत् क्वचित् सङ्कुचितं भवति। अन्यासु भाषासु यादृशं साहित्यं वर्तते, यादृशं वैचारिकं वैज्ञानिकं साहित्यं वर्तते, तद्विषये तेषां ज्ञानं न भवति। शास्त्राणां संस्कृतशास्त्राणां ज्ञानं भवति, किन्तु भारतीयज्ञानविज्ञानपरम्परायाः अत्यन्तमेव विशालं क्षेत्रं वर्तते। अन्यासु भाषासु अतिमहत् स्मरणीयं चिन्तनं स्यात्, तेन तेषां सम्पर्को न भवति, तेन कश्चन सङ्कोचः आगच्छति तेषां विचारपरम्परायां, विचारसरण्यां। एतस्य सङ्कोचस्य अपाकरणाय विश्वस्य अन्यासु भाषासु, आङ्ग्लभाषायां वा भवेत्, जर्मन् भाषायां वा भवेत्, फ्रेञ्च् भाषायां वा भवेत्, संस्कृतविषये विद्वद्भिर्यद् लिखितं तस्यापि क्वचित् अनुवादः अपेक्षते। ओल्डन्बर्ग् महोदयेन, विण्डिश् महोदयेन, H.H. विल्सन् महोदयेन यदि कश्चन शोधलेखः एतादृशः लिखितः, तस्मिन् सर्वथा नवीनं किञ्चित् प्रतिपादनं वर्तते, तर्हि तस्य संस्कृते अनुवादं विधाय संस्कृतछात्राणां कृते सुलभं तद्विधेयं, तेन तेषां मानसिकं क्षितिजं विस्तृतिं गच्छेत् इति अहं मन्ये। तो समग्रेपि विश्वे, संसारे, अन्येषु देशेषु ये संस्कृतविद्वांसः सन्ति ते किं चिन्तयन्ति, तेषां चिन्तने यदि किञ्चित् नवीन्यं विलक्षणं वर्तते, तत् संस्कृतमाध्यमेन संस्कृतछात्राणां कृते सुलभं स्यात्। संस्कृते यद् वर्तते तस्यापि अनुवादः भारतीयभाषासु यदि कर्तुं शक्यते तर्हि सोऽपि करणीयः। संस्कृतस्य ये गौरवग्रन्थाः सन्ति, शास्त्रग्रन्थाः सन्ति, तेषां टीकाः हिन्दीभाषायां, प्रादेशिकभाषासु वा यदि विधाय प्रकाश्यन्ते, तत्रापि अत्यन्तमेव आवश्यकता इदानीं जागर्ति। यद् शोभनाः अनुवादाः, अत्यन्तमेव उपादेयाः टीकाः सर्वेषां शास्त्रग्रन्थानां न सन्ति। तत्सर्वम् अन्विष्य विदुषां या समितिः विशेषज्ञानां भवेत्, केषां संस्कृतग्रन्थानां हिन्द्यां वा भारतीयभाषासु वा अनुवादः करणीयः, केषां च विश्वभाषाणां साहित्यस्य केषां ग्रन्थानां संस्कृते अनुवादः करणीयः इति सूचीनिर्माणं भवेत्। तदनन्तरं तादृशी प्रवृत्तिर्भवेत्, तेन समधिकतरं विकासः प्रकाशनविभागस्य भविष्यति इति अहं मन्ये। महोदय, कुलपतिरूपेण भवद्भिः किमपि तादृशं कार्यं सङ्कल्पितं स्यात् यत् कर्तुं न शक्तवन्तः इति यद्यपि स्मरन्ति, अथवा मया एतद् इतोपि करणीयम् आसीत् इति कश्चन भावः इदानीम् अस्ति वा? बहूनि कार्याणि अपूर्णानि त्यक्तानि, एतत्तु भवत्येव। 5 वर्षीयकाले कश्चन जनः कुलपतित्वेन सर्वं यत् किमपि चिन्तितं सङ्कल्पितं, ये स्वप्नाः दृष्टाः, तान् सर्वान् पूरयितुं न शक्नोति। एकं लघुप्रकरणं वर्तते, तत्र देहल्यां परिसरः भवेत्, तत्कृते महान् प्रयासः कृतः। तत्कृते पञ्जिकाः अपि तत्र मन्त्रालये अस्माकं प्रगतिपथे अग्रे सारिण्य आसन्। मन्त्रिणं प्रति अपि अन्तिमा पञ्जिका तत्र आसीत् यत् एतत् भूमिखण्डः प्रदास्यते, इयं तत्र क्वचित् आसीत्, किन्तु एतादृशी स्थितिः आसीत्, किन्तु तत् कर्तुं नैव अहम् अशक्नुवम्। इदानीं देहल्यां तत्र शोभना परिसरः भवेत्, अस्माकं विश्वविद्यालयस्य इदानीं कर्तुं शक्यते। बगोला ग्रामे, हरियाणा प्रान्ते यः महाविद्यालयः, तस्य सर्वेपि अध्यापकाः, तस्य प्रबन्धसमितिः एतत् प्रस्तावितवती यद् अस्माकं महाविद्यालयं परिसरत्वेन स्वीकरोतु संस्थानं। तत्कृतेपि कार्यं प्रचलति स्म। UGC अनुमतिं दद्यात् इति तत्र पञ्जिका कृता, तदपि कार्यम् अपूर्णं। यतोहि अस्माकं देहलीतः अत्यन्तमेव नेदीयान् वर्तते सः महाविद्यालयः, तो प्रायशः देहल्यामेव अस्माकम् अत्यन्तमेव भव्यः परिसरः भवेत्, यतोहि विशालः भूमिखण्डः तस्य महाविद्यालयस्य वर्तते। तो अयं सङ्कल्पः न तथा चरितार्थतां गतः। नाट्यशास्त्रस्य सम्पूर्णः विकसितम् अन्ताराष्ट्रियम् अध्ययनकेन्द्रं भवतु, तत्र रङ्गमण्डलं भवतु, तत्र प्रतिदिनं नाटकानि संस्कृतरूपकाणि प्रयुज्येरन्, तत्र सङ्ग्रहालयः भवेत्, प्राचीननाट्यपरम्परायाः प्रदर्शनाय तत्र सङ्ग्रहालयोऽपि भवेत्, तत्र दृश्यश्रव्यकार्यक्रमाः
नित्यं प्रचलेत् तत् अन्ताराष्ट्रीयस्तरीयं पर्यटकानां कृते केन्द्रं तादृशं भवेत् इत्यपि कश्चन सङ्कल्पः स्वप्नः यः आसीत् तत्कृते इदानीं व्यवस्था कर्तुं शक्यते। पृथक् यदि विशालः भूमिखण्डः प्राप्यते तत्र एतादृशम् अन्ताराष्ट्रीयनाट्यशास्त्र अनुसन्धानकेन्द्रं प्रायोगिकं च केन्द्रं निर्मातुं शक्यते यत्र समग्रस्यापि संसारस्य दृष्टिः भवेत् यत् एतद् विलक्षणं किमपि जातम् एतादृशं तु अन्यत्र न दृष्टम् इति अस्माकं नाट्यपरम्परायाः समग्रं वैभवं यत्र उन्मीलतु एतादृशम् अस्माभिः किमपि कर्तुं शक्यते। यः स्वप्नः मया दृष्टः तस्य इदानीं सम्भावना वर्तते यद् इदानीं साकारतां गच्छेत् मया यद्यत् कृतं तत्तद् इदानीं ये कुलपतयः सन्ति ते चरितार्थयितुं शक्नुवन्ति ते अवगच्छन्ति ते चरितार्थतां नेष्यन्ति इति मम विश्वासः वर्तते। एतत् मम कृते महता सन्तोषस्य वस्तुतः विषयः वर्तते। आचार्याः, केन्द्रीयसंस्कृतविश्वविद्यालये इदानीं बहवः नवाचाराः प्रचलन्ति। विविधेषु समसामयिकविषयेषु यथा विधिशास्त्रम् अवलम्ब्य पुनश्च प्रबन्धनम् अवलम्ब्य एवं बहुविधविषयेषु इदानीं नूतनाः पाठ्यक्रमाः अपि समारब्धाः सन्ति। इदानीं मम प्रश्नः अस्ति, इदानीम् आधुनिकतकनीकीप्रयोगः अपि संवर्धितः, किन्तु एतस्य विश्वविद्यालयस्य यत् मुख्यं प्रयोजनं शास्त्रसंरक्षणम् आसीत्, किम् एतैः विविधैः कार्यक्रमैः तत् प्रयोजनं बाधितं तु न भवेत् इति आशङ्का बहूनां विदुषां मनसि अपि अस्ति। यदा पङ्क्तिपाठस्य या परम्परा अस्ति विश्वविद्यालये, इदानीं बहुविधनूतनाः प्रकल्पाः नूतनाः कार्यक्रमाः किमत्र अस्माभिः कथं भवितव्यम् इति किञ्चित् मार्गदर्शनं कुर्वन्तु। इयं समस्या तु पूर्वमपि अस्माभिः तत्र परामृष्टा वर्तते। इयं समस्या वर्तते, अस्याः समस्यायाः अस्माभिः सामुख्यं करणीयं। एकं प्रसङ्गम् अहं पुरातनशास्त्रपरम्परायाः स्मरामि, यतोहि प्राचीनैरपि आचार्यैः एतादृश्याः समस्याः तत्र सामुख्यं विहितं। राजशेखरेण काव्यमीमांसायां साहित्यविद्यायाः इतिहासः तत्र किञ्चित् निर्दिष्टः वर्तते। तत्र साहित्यविद्यायाः आसीत् तस्य नाना शाखाः सञ्जाताः। तो रसशास्त्रमादाय केनचित् आचार्येण ग्रन्थः प्रणीतः, अनन्तरं च अलङ्कारमादाय केनचित् ग्रन्थः प्रणीतः, अन्यद् विषयम् आदाय केनचित् अन्यः ग्रन्थः प्रणीतः। तो पृथक् पृथक् एतेषाम् उपशास्त्राणां विषयाणां वा अध्ययनं प्रारब्धं। तत्र राजशेखरः लिखति यद् इत्थं च प्रकीर्णत्वात् सा किञ्चित् उच्छिषिदे। प्रकीर्णत्वात् तस्याः साहित्यविद्यायाः किञ्चित् उच्छेदः सञ्जातः। यदि यथा प्रकीर्णता भवति तदा मूलस्य उच्छेदः क्वचित् जायते इति समस्या प्राचीनैरपि आचार्यैः अनुभूता। कामसूत्रेपि एतत् लिखितं वर्तते वात्स्यायनेन यत् कामशास्त्रस्य नाना शाखाः पृथक् पृथक् ग्रहीताः। तो समग्रं यत् कामसूत्रम् आसीत् तस्य उच्छेदः सञ्जातः। अत एव अहं पुनरपि कामसूत्रस्य पुनरुन्मेषं करोमि, सङ्कलय्य सर्वमपि कामसूत्रम् एकत्र प्रस्तौमि इति वात्स्यायनः तत्र लिखति। एवमेव राजशेखरोऽपि सङ्कल्पयति यत् साहित्यविद्यायाः उच्छेदः जायते, यद् ध्वनिमादाय केवलम् आनन्दवर्धनः परामर्शं करोति, केचन आलङ्कारिका अलङ्कारमेव आदाय परामर्शं कुर्वन्ति, तो समग्रं परिदृश्यं लुप्यति इति उच्छेदः क्वचित् क्वचित् समग्रायाः परम्परायाः जायते। सामग्र्यं तत्र सम्पूर्णता तत्र नश्यति इति अनुभूयते। तो अस्याः उपायः अयमेव वर्तते यद् या नवीनाः दिशाः उन्मीलिताः सन्ति, नवीनानि उपकरणानि, नवीनानि क्षेत्राणि यानि उपादीयन्ते तानि भवन्तु, तिष्ठन्तु, किन्तु मूलस्य यदा यदा उच्छेदः अनुभूयेत तदा तदा पुनः मूलानुसन्धानं करणीयं। तो केचन जनाः तत्कार्येऽपि नियोजनीयाः। तादृशाः पण्डिताः तिष्ठन्तु अस्माकं संस्थासु, ये पुनः पुनः यदा यदा मूलोच्छेदः अनुभूयेत तदा तदा पुनः सम्पूर्णं शास्त्रपरम्परां प्रकाशयेयुः, यद् एतत् सर्वं विस्मृते एतस्य पुनः अनुसन्धानं क्रियताम् इति केचन पण्डिताः समग्रं स्वरूपं शास्त्रपरम्परायाः रक्षितुं नियोजनीयाः। अन्ये अपरे च यत् प्रकीर्णता वर्तते या विस्तारः वर्तते तस्यां दिशि अग्रे गमनाय नियोजनीयाः इत्येव अयमेव उपायः अहं मन्ये। अयमेव उपायः तत्र उपकारकः स्यात्। यथा क्वचित्
आधुनिके भारते अपि आधुनिकसंस्कृतविभागेषु पण्डित इति पदं क्वचित् तैः स्थापितं सङ्कल्पितं यत् पारम्परिकस्य पण्डितस्य नियुक्तिः करणीया आधुनिकसंस्कृतविश्वविद्यालयानाम् आधुनिकसंस्कृतविभागेषु आधुनिकपद्धत्या शिक्षा दीयते, किन्तु पारम्परिकी रीतिर्या वर्तते सापि अस्माभिः अनुसन्धेया। तस्याः कृते अस्माभिः शास्त्रज्ञः पण्डितः विभागे अध्यापकत्वेन नियोजनीयः इति सङ्कल्पः आसीत्। तेनैव प्राचीनस्य रक्षा कर्तुं शक्यते, शास्त्रपरम्परायाः रक्षा कर्तुं शक्यते। उभयोः सह अवस्थानं भवति, उभयोः सह अवस्थानेन उभयोः रक्षा कर्तुं शक्यते। अयमेव वर्तते। समस्या तु वर्तते, समस्यायाः उपायः अस्माभिः चिन्तनीयः। उपाये चिन्तिते तत्कृते तथा प्रयासः करणीयः, तत्कृते पण्डिताः नियोजनीयाः, आधुनिकाश्च नियोजनीयाः। अस्माकं स्वतन्त्रतायाः 100 वर्षाणि यदा भविष्यन्ति 2047 तदा भारतं विकसितं भवेत् इति काचित् कल्पना अस्ति। सर्वेपि भारतीयाः वयं स्वस्वक्षेत्रे तदर्थं कार्यं कुर्वन्तः स्मः। यदा विकसितं भारतं भविष्यति तदानीं केन्द्रीयसंस्कृतविश्वविद्यालयस्य चित्रं कीदृशं भवेत्, कथम् अस्माभिः अग्रे प्रवर्तनीयम् इति अस्माकं जिज्ञासा। अत्यन्तमेव महत्त्वपूर्णः प्रश्नः वर्तते। अस्माकं देशे स्वतन्त्रे जाते वास्तविकी स्वतन्त्रता लब्धा वा न वा इत्यपि विचारणीयः प्रश्नः वर्तते। विकसितस्य देशस्य विकसितस्य राष्ट्रस्य किं तावल्लक्षणम् इत्यपि अत्र विमर्शार्हः प्रश्नः वर्तते। मम मतौ तु यत्र सर्वेपि जनाः अस्माकं देशे कोटिशः ये सामान्याः जनाः सन्ति ते सर्वविधं सौविध्यं लभन्ते, सर्वेषां कृते गृहाणि सन्ति, सर्वेषां कृते अन्नं भोजनं च लभ्यते, वस्त्राणि लभ्यन्ते। यदि ये दलिताः सन्ति, निम्नवर्गीयाः सन्ति, सर्वे ते सम्पन्नाः भवेयुः, सर्वे ते यथावश्यकं यथापेक्षितं जीवनं यापयन्ति, तदा तु विकसितं राष्ट्रं भवेत्। यदि केवलं केचनैव धनिकाः सर्वविधं सौख्यं लभन्ते, अन्ये च अपरे 80% जनाः तथा स्वतन्त्राः न जाताः, आत्मनिर्भराः न जाताः, सर्वेषां कृते उद्योगः नास्ति, तर्हि तु विकसितं राष्ट्रं न विपदेष्टुं शक्यते। अस्माकं 47-उत्तर-2000 वर्षे ये कोटिशो ये भारतीयाः जनाः सन्ति ते सर्वे विकसिताः स्युः। सर्वा जनता यदि विकसिता भवति तर्हि विकसितं राष्ट्रं भवेत् इति मम मतौ आयाति। अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य किं तत्र दायित्वं वर्तते, तस्य स्वरूपं कीदृशं भवेत्। अत्र मम मतौ एतदेव आयाति यत् स्वतन्त्रता भवति न केवलं राजनैतिकी स्वतन्त्रता, सांस्कृतिकी स्वतन्त्रता भवति, मानसिकी स्वतन्त्रता भवति, वैचारिकी स्वतन्त्रता भवति। प्रतिभा यदा उत्फुल्लं आत्मनिर्भरं विकसति सा वस्तुतः स्वतन्त्रता भवति। अतएव याः शिक्षणसंस्थाः सन्ति तासां शिक्षणसंस्थानाम् एतत् दायित्वं वर्तते यद् वैचारिकी स्वतन्त्रता जनैः कथं प्राप्तव्या स्यात्। अस्माकं शैवदर्शने स्वातन्त्र्यस्य स्वरूपं तैः परामृष्टं। वैयक्तिकी स्वतन्त्रता भवति, समाजस्य स्वतन्त्रता भवति, राष्ट्रस्य परिवारस्य स्वतन्त्रता भवति इति स्वतन्त्रतायाः स्वाधीनतायाः नानारूपाणि सन्ति। तो सर्वेषु स्तरेषु स्वतन्त्रता अस्माकं भवेत्, किन्तु उच्छृङ्खलता न भवेत्, निरङ्कुशता न भवेत् इति एतादृशं यत् स्वातन्त्र्यस्वरूपं वर्तते तत्र वैचारिकस्य स्वराज्यस्य कृते अस्माकं शिक्षणसंस्थाभिः प्रयत्नो विधेयः। तत्र मानसिकी दासता न भवेत्। अस्माकं मानसिकी आत्मनिर्भरता यदि प्राप्यते तर्हि वास्तविकी स्वतन्त्रता स्यात्। अस्माकं शास्त्रपरम्परासु यस्याः स्वतन्त्रतायाः माहात्म्यं वर्णितं सा स्वतन्त्रता अस्माकं शिक्षणसंस्थानाम् उद्देश्यभूता लक्ष्यभूता स्यात्। तस्याः स्वतन्त्रतायाः कृते चिन्तनं कथं विधेयम्, अस्माकं छात्रैः तत्र विचारः कथं करणीयः, विमर्शः कथं करणीयः, तत्र न्यायदर्शने विचारप्रणाली यथा निर्दिष्टा, वादपरम्परायाः अस्माकं महती वर्तते, तर्कः कथं करणीयः, कथं प्रश्नाः उत्थापनीयाः,
तत्र तेन मानसिकी स्वतन्त्रता प्राप्येत तत्र शिक्षणसंस्थानाम् अतिमहत् दायित्वं भवितुमर्हति, अतिमहती भूमिका तत्र भवितुमर्हति। तस्य कृते अस्माभिः स्वीयाः पाठ्यक्रमाः तथा संशोधनीयाः, यत्र येषु तर्कप्रणाली तर्कः कथं करणीयः, परस्परं विमर्शः कथं करणीयः, विमर्शः कथं प्रवर्तेत, कथं प्रश्नाः समुचिताः प्रश्नाः कथम् उत्थापनीयाः इति यदि शिक्षणसंस्थासु शास्त्रपरम्परायाः पुनरुद्धारं कृत्वा अस्माकं विचारप्रणाली छात्रेषु कथं निधापिता स्यात् इति एतादृशी व्यवस्था अस्माकं पाठ्यप्रणाल्यां यदि निधाप्येत तर्हि अतिमहती भूमिका अस्माकं संस्कृतविश्वविद्यालयस्य तत्र वास्तविकी स्वतन्त्रता अस्माकं राष्ट्रस्य या वर्तते, या अस्माकं लक्ष्यभूता वर्तते 47-उत्तर-द्विसहस्रतमस्य वर्षस्य कृते, तस्य अवाप्तये केन्द्रीयसंस्कृतविश्वविद्यालयस्य सकारात्मकम् अवदानं भवितुमर्हति। अपरः कश्चन अस्माकं युवकानां पक्षतः प्रश्नः भवति, किमर्थं वयं संस्कृतं पठेम, युवानः किमर्थं संस्कृतं पठेयुः, किमर्थं तैः संस्कृतस्य अध्ययनं कर्तव्यम् इति बहुत्र प्रश्नः आगच्छति। किं तत्र अस्माभिः वक्तव्यं? युवानः तावत् बोद्धव्या यत् संस्कृतं मुक्तये आनन्दाय व्यक्तित्वस्य विकासाय अपि अध्येतव्यं भवति। केवलम् उद्यमप्राप्तये शिक्षा न भवति। यदि केवलम् उद्यमप्राप्तये शिक्षा यदि अधीयते तर्हि शिक्षायाः प्रयोजनं नैव परिपूर्णं भवति। जीवनस्य तत्र आनन्दः न भवति, जीवनस्य परिपूर्णता न भवति। अनन्तरं यदा 40 वर्षस्य आयुर्भवति, 50 वर्षस्य आयुर्भवति तदा ते अनुभवन्ति। इदानीं तु युवानः सन्ति, तो इदानीं तेषां केवलम् आकाङ्क्षा भवति यत् कथञ्चित् अहम् उद्यमं प्राप्नुयाम्। किन्तु यदा प्रौढावस्था प्राप्येत तदा ते अनुभवेयुः यत् संस्कृतं नाधीतम्, अतएव अपूर्णता अस्माकम् आगता। एतादृशः मम प्रत्यक्ष अनुभवः वर्तते यत् विदेशेभ्यः जनाः आगच्छन्ति, स्वकीयां महतीं सेवां त्यक्त्वा विज्ञानक्षेत्रे कस्मिंश्चित् उद्योगे वा कार्पोरेट् मध्ये वा महती अत्यन्तमेव सम्पन्नं वेतनं यत्र लभ्यते तादृशी सेवा वर्तते, किन्तु तां त्यक्त्वा भारते आगच्छति। अष्टाध्यायी मया अध्येतव्या, संस्कृतं मया अध्येतव्यं, वेदान्तदर्शनं मया अध्येतव्यम् इति कथयन्तः ते गुरून् उपसर्पन्ति। वैदेशिकाः आगच्छन्ति, तो ते यदि अनुभवन्ति तर्हि अस्माकं युवानोऽपि प्रौढावस्थायाम् अनुभवेयुः यद् इयम् अपूर्णता अस्माकं जीवने आगता, यद् अस्माकं शास्त्रपरम्परा, अस्माकं विचारपरम्परा, आचार्यपरम्परा, संस्कृतपरम्परा अस्माभिः त्यक्ता, तेन अस्माकं जीवने अपूर्णता आगता। तेन जीवनस्य यः महान् आनन्दः वर्तते, मुक्तिर्वर्तते अस्माकं व्यक्तित्वस्य, सा अस्माभिः क्षपिता, सा अस्माभिः नैव लब्धा, परस्तात् अनुभवेयुः। अतएव यदि इदानीमेव यदि बोधिताः स्युः तर्हि ते संस्कृतस्य अध्ययने प्रवृत्ताः स्युः। संस्कृतस्य अध्ययनं विज्ञानस्य अध्ययनेन सह उद्यमस्य प्राप्ते या विद्या अधीयते तया सह संस्कृतस्यापि अध्ययनं ते कुर्वन्तु इति ते बोधनीयाः। तेन परिपूर्णता जीवने भवेत्। तो द्वे विद्ये अध्येतव्ये इति उपनिषदः समामनन्ति। पराच अपराच विद्यां च यस्तद्वेदो वयं सः इति उपनिषदः कथयन्ति। तो ते अविद्याम् अधीयानाः स्युः, अविद्यायाः अध्ययनं कुर्वन्तु। सांसारिक्या या विद्याः सन्ति, सङ्गणकशास्त्रं वा भवेत्, तत्र मैनेज्मेंट विज्ञानं वा भवेत्, अन्या अपरा वाणिज्यं किमपि भवेत्, सर्वा ते अध्येतव्याः। किन्तु तेन व्यक्तित्वस्य परिपूर्णता न स्यात्। व्यक्तित्वस्य परिपूर्णता नानाभाषाणाम् अध्ययनेन, भाषापि परिपूर्णताम् आददाति। तो यावान् अभ्यासः भाषायाः कृते, भाषासु यावती प्रवीणता भवति तावानेव अस्माकं व्यक्तित्वं समुन्मीलति। अस्माकम् इयं समस्या वर्तते यत् अस्माकं शब्दराशिः सङ्कुचितः। केवलं दैनन्दिनप्रयोगाय यावन्तः शब्दाः उपादेयाः भवन्ति तावन्तेव शब्दाः अस्माकं समाजे उपादेयन्ते, उच्चार्यन्ते। तेन अस्माकं शब्दकोशः अत्यन्तं सीमितः जातः। शब्दकोशे सीमिते जाते अनुभवसंसारः सीमितः जातः। अनुभवसंसारे सीमिते जाते जीवनस्य बहु अस्माभिः हापितं भवति, जीवनस्य बहु अस्माभिः त्यज्यते। अतएव भाषाणाम् अध्ययनं, तेन सह संस्कृतं तु परिपूर्णा भाषा वर्तते, समृद्धतमा भाषा वर्तते।
तस्या अध्ययनेन सह व्यक्तित्वस्य विकासः शास्त्राणां तद्द्वारेण अध्ययनं तेन व्यक्तित्वस्य परिपूर्णता जायेत आनन्दस्य प्राप्तिर्भवेत् मुक्तिः अन्ततः प्राप्येत वेदान्तसम्मता मुक्तिर्न मया काङ्क्षते किन्तु यत्र परिपूर्णता अनुभूयते यत्र अस्माभिः मया किञ्चित् तथा लब्धं येन परिपूर्णम् अहम् आत्मानं मन्ये आनन्दम् अनुभवामि अन्तः यथा संस्कृतं साहित्यम् अस्माभिः यदा पठ्यते अधीयते तदा यः आनन्दः प्राप्यते तेन आत्मनः कञ्चुकानि व्यपगच्छन्ति दूरीभवन्ति तेन मुक्तिः अस्माभिः अनुभूयते अन्तश्चेतसि कालिदासस्य काव्यं पठामः वाल्मीकिरामायणं पठामः तेन अस्माभिः मुक्तिः अनुभूयते तो तस्यापि आवश्यकता वर्तते तो विद्यापि अध्येतव्या अविद्यापि अध्येतव्या इति युवानः बोधनीयाः सांसारिक्या विद्या ते कामम् अभ्यस्यन्तु किन्तु संस्कृतमपि तैः अध्येतव्यं शास्त्राण्यपि अध्येतव्यानि तेन परिपूर्णता भवेत् इति अस्माकं तत्र कथनं वर्तते। आचार्य उच्चशिक्षाक्षेत्रे विशेषतः संस्कृतविषये यदि वयम् अनुसन्धानस्य वर्तमानदशां पश्यामः इदानीं बहुत्र एवम् अवलोक्यते पृष्ठपेषणं जायमानमस्ति अनुसन्धानकार्येषु PhD विद्यावारिधि इत्यादि कर्मसु। इदानीम् IKS भारतीयज्ञानपरम्परायाः कृते नूतनानि अनुसन्धानानि कर्तव्यानि। इदानीं के विषयाः अस्माकं ज्ञानपरम्परायाः इदानीमपि असंस्पृष्टाः सन्ति कुत्र तैः अनुसन्धाने प्रवृत्तिः विधेया इति एका जिज्ञासा अस्माकम्। अयमपि उत्तमः प्रश्नः वर्तते। वायुवाः इति भवतां या कथा वर्तते व्यङ्ग्यरूपेण एतत् सम्यक् उक्तमेव अस्ति। मम तावत् एतद् मनसि विचारः प्रादुर्भवति यद् केचन विषयाः कानिचित् प्रस्थानानि काश्चन शास्त्रपरम्पराः इदानीमपि अस्पृष्टाः सन्ति। यथा नाट्यशास्त्रस्य तथा चर्चा न भवति यदा भारतीयज्ञानपरम्परायाः चर्चा यत्र यत्र भवति तत्र तत्र नाट्यशास्त्रमपि ज्ञानपरम्परायाः अङ्गभूतं शास्त्रं किमपि वर्तते इति तस्य तावती चर्चा मया न श्रुता। ते वेदान्तदर्शनम् आयुर्वेदः धनुर्वेदः तत्र वनस्पतिशास्त्रम् इति प्राचीनशास्त्राणां वेदानां पुराणानां च ते नामानि कीर्तयन्ति किन्तु नाट्यशास्त्रम् उपेक्षितं प्रायशः वर्तते। तत्र महती सम्भावना वर्तते यतोहि समग्रेऽपि संसारे इदानीं किमपि काचन जिज्ञासा वर्तते भारतीयनाट्यस्य स्वरूपं कीदृशं तो भारते प्राचीनकाले नाट्यानां प्रयोगाः कथं भवन्ति स्म तेन सम्पृक्तं तेन संसक्तं शास्त्रं वर्तते सौन्दर्यशास्त्रम्। एतत् भारतस्य अतिमहद् अवदानं वर्तते यत् जीवनस्य अत्यन्तं भव्य उदात्त सुन्दररूपेण कथम् अस्माभिः यापनं करणीयम् एतद् यत् सौन्दर्यशास्त्रं वर्तते तत् कलासु कवितायां साहित्ये तु वर्तते एव सौन्दर्यानुभूतिः कथम् अस्माभिः करणीया इति तत्र कलासु साहित्ये कवितायां वर्तते किन्तु व्यावहारिके जीवनेपि कथं सौन्दर्यम् अवतरेत् इति सौन्दर्यशास्त्रमपि तत्र इण्डियन् नालेज् सिस्टम् मध्ये भारतीयज्ञानपरम्परा मध्ये अस्माभिः संरक्षणीयं भवति। तत्र केषुचित् शास्त्रेषु सौन्दर्यशास्त्रस्य चर्चा वर्तते। चरकसंहितायां स्वस्थस्य मनुष्यस्य लक्षणं यद् वर्तते तत्र सौन्दर्यस्यापि चर्चा कृता वर्तते। सौन्दर्यं नाम किं वर्तते इति तत्र चर्चा वर्तते। इदानीं समग्रेऽपि संसारे सौन्दर्यशास्त्रस्य माहात्म्यं स्वीक्रियते। यत् सौन्दर्यशास्त्रं यदि त्यज्यते तर्हि जीवनमेव यदि असुन्दरं भवति तर्हि को नाम तादृशस्य जीवनस्य लाभः। तो जीवने सौन्दर्यं कथं भवेत् इति अस्माकम् इदानीं मनुष्यजातेः कृते आकाङ्क्षा वर्तते यत् सर्वेषां जीवनं सौन्दर्यं भवेत् तत्र चारुता रमणीयता भवेत्। अस्माकम् आचार्यास्तु सौन्दर्यस्य नानारूपाणि कथं प्रादुर्भवन्ति जीवने इति चर्चां कुर्वन्ति। कामसूत्रे प्रथमे एव अधिकरणे नागरिकस्य जीवनं कथं भवेत् तस्य भवनं कथं भवेत् तस्य शय्यागारः कथं भवेत् कीदृशानि उपकरणानि तेन तत्र स्थाप्यानि कीदृशी तस्य वाटिका भवेत् इति सर्वं तत्र चर्चितं वर्तते निरूपितं वर्तते। तो सौन्दर्यशास्त्रस्यापि चर्चा संस्कृतशास्त्रपरम्परायां यत्र यत्र वर्तते ततः सौन्दर्यशास्त्रस्य अस्माकं भारतीयज्ञानपरम्परायाम् एकं प्रस्थानमिदं वर्तते इति कृत्वा ग्रहणम् अस्माभिः करणीयं। तेन ग्लोबल् एस्थेटिक्स्
इति विधा काचन वर्तते। भारतीयं सौन्दर्यशास्त्रं वैश्विकं शास्त्रं च उभयोः तारतम्यम् अस्माभिः परीक्षणीयं। तो अस्माकं सौन्दर्यशास्त्रस्य कः विशेषः इति तत्र परीक्षा करणीया इति एकं क्षेत्रं वर्तते। तत्रापि अनुसन्धित्सा अस्माकं भवेत्, तत्रापि अनुसन्धानं कर्तुं शक्यते। नाट्यशास्त्रे नवीना दिशा सन्ति, तासु अनुसन्धानं कर्तुं शक्यते। मया काश्चन संगोष्ठ्यः आयोजिताः अस्पष्टेषु विषयेषु, यथा संस्कृते इस्लामपरम्परायाः योगदानम् इति। प्रायशः एतद् विषयं श्रुत्वा ब्रुवः सङ्कोचयेयुः पण्डिताः, किन्तु अस्माभिः सङ्गोष्ठी आयोजिता। इदानीमपि जनाः पृच्छन्ति यत् भवतां या सङ्गोष्ठी आयोजिता तस्य पुस्तकं प्रकाशितमभवत्, इदानीं तत् पुस्तकं न लभ्यते। अस्माकं महती जिज्ञासा वर्तते। जनाः जिज्ञासन्ते मुस्लिम काले मुस्लिमशासकानां संरक्षणे बहु साहित्यं संस्कृते विरचितं। तद् अत्यन्तं महत्त्वपूर्णं वर्तते। वैदेशिकाः ये अनुसन्धानं कुर्वन्ति तेषु एकस्य अयं निष्कर्षः वर्तते यत् पंचदशशतकात् 15th सेञ्चुरीतः आरभ्य षोडशशतकं यावत् 100 वर्षाणां यः कालः वर्तते सः संस्कृतसाहित्यस्य स्वर्णकालः वर्तते। यतोहि अत्यन्तं विपुलं साहित्यं, नवीनं साहित्यं तत्र विरचितं। मुस्लिमशासकानां प्रशस्तया भव्या लिखिताः इति तु वर्तते। तत्र इतिहासोऽपि तत्र ज्ञायते। ऐतिहासिकानि महाकाव्यानि लिखितानि, शिलालेखाः बहवः सन्ति, किन्तु कोशग्रन्थाः विरचिताः। पार्सीकसंस्कृतभाषा कोशग्रन्थाः तदानीं विरचिताः। नवीना ज्ञानसामग्री तत्र विरचिता। पार्सीकभाषायाः सम्पर्केण नवीना ज्ञानदिशा उद्घाटिताः। तत् साहित्यम् अत्यन्तमेव महत्त्वपूर्णं वर्तते। यत् समग्रस्य एशिया महाद्वीपस्य या संस्कृतिर्वर्तते तस्याः प्रतिफलनं तस्मिन् साहित्ये वर्तते। तत्र पार्सीकभाषायाः अरबदेशानां परम्पराणां समायोगः भारतीयपरम्पराभिः भवति इति तत्र संस्कृतेपि काश्चन नवीनाः प्रवृत्तयः परिलक्षिताः भवन्ति। तत्रापि अनुसन्धानम् अस्माकं भवेत्। संस्कृते केवलं धार्मिकं साहित्यं वर्तते, दार्शनिकं साहित्यं वर्तते, शृङ्गारप्रधानं साहित्यं वर्तते इति काचन धारणा वर्तते। मया एकं कार्यं कृतं यत् संस्कृते दलितानां निम्नवर्गीयजनानां वर्णनं कुत्र कुत्र प्राप्यते, संस्कृते श्रमिकाणां ग्रामीणजीवनानां वर्णनं कुत्र प्राप्यते इति मम 2-3 पुस्तकानि सन्ति। तान्यपि पुस्तकानि अत्यन्तं कौतुकेन जिज्ञासया अन्यभाषाणां ये समीक्षकाः सन्ति ते अवलोकयन्ति। तासां कृते ते मां प्रशंसन्ति यत् संस्कृते लोकधर्मी परम्परा काचन वर्तते। मम तत्र कथनम् एतद् वर्तते यत् संस्कृते ग्रामे निवसन्तः कवयः अपि संस्कृते कवयन्ति। पञ्चमशतकात् ऊनविंशशतकं यावत् प्रायशः 1,500 वर्षाणां संस्कृते लोकसाहित्यपरम्परा वर्तते। लोककथा संस्कृते लिखिता, ग्रामजीवनं तत्र चित्रितं, श्रमिकाणां हालिकानां ये तत्र पामर इति शब्दः प्रयुज्यते डेली वेजर इत्यस्य कृते। प्रतिदिनं किञ्चित् वेतनं लभ्यते, अन्नं वा लभते, तत्र कृषिकर्मणि व्रतिं करोति, तस्य कृते पामर इति शब्दः प्रयुज्यते। शब्दावली भिन्ना जायते। या तत्र कविता वर्तते, लोकधर्म लौकिकजीवनम् आश्रित्य, ग्रामजीवनम् आश्रित्य या कविता वर्तते संस्कृतस्य, तत्र आवाहनकाः भिन्नाः सन्ति, शब्दावली क्वचित् भिन्ना वर्तते। तस्याः कवितायाः प्रस्थानं वर्तते। तत्र महाकवयः प्रादुर्भूताः, ते सर्वे उपेक्षिताः कवयः सन्ति। योगेश्वरः वर्तते, केशटः वर्तते, अभिनन्दः वर्तते। तेषां कविता अत्यन्तमेव तेजस्विनी कविता वर्तते। एवमेव विरोधस्य प्रतिरोधस्यापि कविता संस्कृते वर्तते। महिषशतकम् इति काव्यं वर्तते, अत्यन्तमेव महनीयं काव्यं वर्तते, प्रौढा कविता वर्तते। किन्तु महिषम् आधारीकृत्य प्रणीतं काव्यम् एक वाञ्छानाथ पण्डितेन तत्र कीदृशी तेजस्विता वर्तते, शासकाः तेन कथं समाहूताः, कथं अत्यन्तमेव विरोधभाषया तेन शासकानां कृते अपशब्दाः अपि क्वचित् प्रयुक्ताः। एतादृशी अपि कविता परम्परा संस्कृते वर्तते। विरोधस्य परम्परा वर्तते, सामान्यजनजीवनस्य चित्रणपरम्परा संस्कृते वर्तते। एतादृशाः विषयाः, नवीनाः विषयाः अस्माभिः गवेषणीयाः, येन संस्कृतं प्रति या धारणा वर्तते यद् अस्याः क्षेत्रं केवलं कर्मकाण्डस्य वर्तते, केवलं धार्मिकसाहित्यस्य वर्तते, शृङ्गारसाहित्यस्य वर्तते इति धारणा त्रुटिता भवेत् इति अस्य कृते
संस्कृते इतरपरम्पराणां यथा समावेशः सञ्जातः तदपि अस्माभिः संस्कृते क्रिश्चियन् धर्मम् अधिकृत्य साहित्यं वर्तते। क्रिस्तुभागवतं महनीयं महाकाव्यं वर्तते। क्रिस्तुविषये साहित्यं वर्तते। भविष्यपुराणे क्रिस्तोर्वर्णनं वर्तते। क्रिस्तुः कथं भारते आगतः, तेन कथं स्वधर्मप्रचारः कृतः इति भविष्यपुराणे वर्णितं वर्तते। तो क्रिस्तुधर्मस्य प्रचारस्तु भारते प्रायशः 200 वर्षेभ्यः प्राक् सञ्जातः। तत्र सेण्ट् पाल् इति चर्च् तत्र स्थापितं वर्तते। एतादृशी विविधा परम्परा धर्मस्य वर्तते अस्माकं। तो अस्माकं गुरुकुलेषु तादृशापि विषयाः समावेशिताः अस्माकम् आचार्यैः, ये वैदेशिकविद्यानां विषयाः आसन्। यथा शुक्रनीतौ 32 विद्याः गुरुकुलेषु अध्येयाः, तत्र यावनं दर्शनम् इत्यपि विद्या, अयमपि विषयः शुक्राचार्येण शुक्रनीतौ अस्माकं विद्यापरम्परायां निर्दिष्टः। यावने दर्शने किं भवति, यदि एक एव ईश्वरः तैः मन्यते, यावनदर्शनस्य स्वरूपं तेन तत्र वर्णितं। तत्तु इस्लामिक् फिलासफी वर्तते। तो 9मे शतके शुक्रनीतिरिति ग्रन्थः वर्तते। तदानीं मुस्लिमाः तुर्काः न आगताः, किन्तु अरब्यदेशैः सह परिचयः वर्तते। तो तेषां कश्चन धर्मः वर्तते, तेषामपि दर्शनं वर्तते, तेपि ज्योतिषं गणितं च जानन्ति इति कृत्वा तेषामपि विज्ञानं, तेषामपि दर्शनम् अस्माभिः अध्येतव्यम् इति एतादृशी उदारा दृष्टिः अस्माकम् आचार्याणां वर्तते। तेन अस्माकं ज्योतिषेपि ताजिक् परम्परा, ताजिक प्रस्थानं तेषां ज्योतिषे वर्तते इति कृत्वा नीलकण्ठेन ताजिक नीलकण्ठी प्रणीता। तो ताजिक शास्त्रस्य तेन अध्ययनं कस्यचित् मौलविना सकाशं गत्वा तेन तत्र कृतं। तो विदेशेष्वपि म्लेच्छेष्वपि अस्माकं क्वचित् शास्त्रं अन्यथा प्रतिष्ठितं वर्तते। तेपि अस्माभिः ऋषिवत् पूज्या इति वराहमिहिरः कथयति। तो अस्माकं विद्यापरम्परायां तादृशी उदारा अस्माभिः दृष्टिर्भवेत्। तेन नवीनेषु विषयेषु अस्माकम् अनुसन्धित्सा जागरिता स्यात् इत्येव वक्तव्यं वर्तते। इदानीं शास्त्रीकक्षायाम्, आचार्यकक्षायां ये छात्राः पठन्ति, तेभ्यः पुनश्च ये शोधकार्यं कुर्वन्ति तादृशाः अस्माकं विश्वविद्यालयस्य अथवा ये केचन संस्कृतविषयं स्वीकृत्य उच्चशिक्षायां पठन्ति, तेभ्यः सर्वेभ्यः छात्रेभ्यः भवतः सन्देशः कः? तेभ्यः छात्रेभ्यः यथा अस्माकं ये उपनिषदां ऋषयः समामनन्ति, तेजस्वी नावधीतमस्तु इति तेषां वचनं वर्तते। तत् गुरूणां कृते शिष्याणां कृते युगपत् विनियुज्यते। अस्माकं गुरूणामपि अस्माकं शिष्याणामपि अध्ययनं तेजस्वी भवतु। तेजस्वी अध्ययनं कथं भवेत्? यदि या शास्त्रपरम्परा वर्तते सा विस्तारिता स्यात्, युगानुकूलं विस्तारिता स्यात्। तो प्रत्येकं शास्त्रस्य इदानीन्तने काले इदानीं कथं सम्यक् विनियोगः अस्माभिः कर्तुं शक्यते। यथा मीमांसादर्शनं यदि अस्माकं न्यायपरम्परायाम्, अस्माकं न्यायालयेषु तस्य विनियोगः कर्तुं शक्यते, तर्हि तथा अस्माभिः चिन्तनीयम्। अस्माकं यद् न्यायदर्शनं वर्तते तस्य विनियोगः अस्माभिः आधुनिकतर्कप्रणाल्याः विकासाय यदि कर्तुं शक्यते तर्हि तथा अस्माभिः चिन्तनीयम्। एवमेव आयुर्वेदशास्त्रस्य आधुनिक औषधिशास्त्रेण सह समन्वयं विधाय अस्माभिः तस्य शास्त्रस्य परम्परा पुनः विस्तारयितुं यदि शक्यते तर्हि तथा अस्माभिः प्रयतनीयम्। तो वेदो विस्तार्यतामयम् इत्यपि तेषाम् अस्माकं ऋषीणां वचनं वर्तते। तेजस्वी अस्माकं यूनाम् अध्ययनं भवतु। प्राचीना या शास्त्रपरम्परा वर्तते तस्याः विस्तारः करणीयः, अध्ययनं करणीयम् इत्येव केवलम् अहं करोमि, कथयामि। मम यत्किमपि जीवनं निर्मितं वर्तते तत् पुस्तकालयेषु स्थित्वा यद् मया अध्ययनं कृतं, पुस्तकेषु यदहं निरतः रमे स्म, तेन महती मम जीवने भूमिका निर्मिता वर्तते। पुस्तकानां मम जीवने अध्ययनस्य, अतएव अध्ययनम् अनिशं करणीयं। संस्कृतछात्रैः शास्त्राणां, प्राचीनसाहित्यस्य, नवीनसाहित्यस्य, आधुनिकभाषाणां साहित्यस्यापि अध्ययनं करणीयम् इत्येव ते सन्देष्टव्याः। इदानीं भवद्भिः उक्तं नवीनसाहित्यं पठनीयम्। अद्यत्वे उच्चशिक्षाक्षेत्रे विशेषतः संस्कृतस्य स्नातकोत्तरपाठ्यक्रमेषु तत्रापि साहित्यस्य
आधुनिकं संस्कृतसाहित्यं पाठ्यक्रमे मरुस्थले कोञ्जद्रुम एव तत्र स्थितिः अस्ति आम्रकुन्दे एव। केचन द्वित्राः आधुनिकाः कवयः तत्र योजिताः स्युः। 10%अपि पाठ्यक्रमस्य भागः आधुनिकसाहित्यस्य क्वचित् अस्ति। इदानीं किं यथा हिन्दीसाहित्यछात्राः वर्तमाने समये यः विमर्शः प्रचलति तस्मिन् विमर्शे ते सम्पृक्ताः भवन्ति, संवादं कुर्वन्ति। अस्माकं संस्कृतछात्राणां विशेषतः साहित्यछात्राणां वयं पृच्छामः कदाचित् यथा 10 आधुनिकसाहित्यकाराणां नामानि वदन्तु, ते इदानीं किं रच्यमानं साहित्यं ते पठन्तः न सन्ति इत्यपि एका चिन्ता। कथम् एतत् चित्रं कथं वयं परिवर्तयितुं शक्नुमः? इयं समस्या अपि वर्तते। समस्या इयं वर्तते यत् संस्कृतस्य साहित्यभाण्डागारः अत्यन्तं विशालः। तस्मात् साहित्यभाण्डागारात् किं पाठ्यक्रमे निवेशनीयं, किं च आनुपादानबुद्धिः कथं तत्र प्रवर्तनीया इति अस्माकं समस्या वर्तते। वेदस्य अंशस्तु भवेदेव, पुराणानि अपि भवेयुः। कालिदासः कथं त्यज्येत, भवभूतिः कथं त्यज्येत, एतावन्तः महान्तः महाकवयः तत्र सञ्जाताः, प्रादुर्भूताः। प्राचीनमेव साहित्यम् अत्यन्तमेव सम्पन्नं वर्तते। अत एव तत् साहित्यं प्रति अस्माकं विशिष्य आकर्षणं भवति, नवीनं प्रति किञ्चित् तत्र वैमुख्यं भवति इति समस्या वर्तते। किन्तु अस्माभिः नवीनेपि साहित्ये तस्य अध्ययने अस्माकं गुरूणां प्रथमं प्रवृत्तिर्भवेत् इति ते बोधनीयाः। अस्माकं ये पंडिताः सन्ति ते एव न स्वीकुर्वन्ति यत् आधुनिके अपि काले संस्कृते नवीनम् उपादेयं साहित्यं विरच्यते। तेषां नासिका संकोचं याति आधुनिकस्य साहित्यस्य नाम श्रुत्वा। अत एव तेषां कार्यशालाः भवन्तु, ते आधुनिकसाहित्यस्य अध्ययनं कुर्वन्तु इति ते प्रथमं प्रवर्तनीयाः। यथा गुरुवः आचरन्ति तथा शिष्याः तद् अनुकुर्वन्ति। शिष्याणामपि आधुनिकसाहित्यस्य अध्ययने प्रवृत्तिर्भवेत्। अनन्तरं च चाय्स् बेस्ड क्रेडिट सिस्टम् इति या प्रणाली वर्तते, तस्यां प्रणाल्याम् आधुनिकसंस्कृतसाहित्यस्य विशिष्टं प्रश्नपत्रं तत्र निवेशनीयं। तु केचन छात्राः आधुनिकसाहित्यस्यापि विशिष्टं प्रश्नपत्रं वा स्वीकुर्वन्तु इति तथा प्रयत्नः करणीयः। अन्यासां भाषाणां ये विभागाः सन्ति ते अपि आधुनिकसंस्कृतसाहित्यं जानन्तु इति तथा प्रयत्नः अस्माभिः करणीयः। तो आधुनिकसंस्कृतसाहित्यस्य यत्र यत्र निवेशः अस्माभिः कर्तुं शक्यते तत्र तस्य निवेशः करणीयः। अन्यथा आधुनिकसंस्कृतसाहित्यस्य इतिहासः अवश्यमेव पाठ्यक्रमेषु निर्धारणीयः। संस्कृतसाहित्यस्य इतिहासः पठनीयः। संस्कृतसाहित्य इतिहासग्रन्थाः ये सन्ति तैः न्यूनान्यूनं परिचयस्तु जायते एव। पाठ्यांशः नैव निर्धार्यते, काव्यं नैव निर्धारितं, किन्तु हिन्दीभाषायां संस्कृतभाषायां वा यदि इतिहासग्रन्थः वर्तते आधुनिकसंस्कृतसाहित्यस्य, तद् तेषां कृते द्रुतपाठाय निवेशनीयः, येन तेषां ज्ञानं भवेत् आधुनिकसंस्कृतसाहित्यविषये। आधुनिकसंस्कृतसाहित्यविषयकः इतिहासग्रन्थः यदि पठ्यते तर्हि तेषां प्रवृत्तिः स्यात् यद् एते महाकवयः सन्ति, इदानीं स्वयं अध्ययनं करोमि एतेषां महाकवीनां। ते मेधाविनः छात्राः ते स्वाध्याय धियापि आधुनिक साहित्यस्य अध्ययने प्रवृत्ताः स्युः इति प्रवृत्तिः कथञ्चित् अस्माभिः यथा जागरिता स्यात् तथा प्रयासः करणीयः। यथा शक्यं पाठ्यक्रमे तु निवेशः भवेदेव आधुनिक संस्कृतसाहित्यस्य। यथा मया कथितम् आधुनिकसंस्कृतसाहित्यस्य समग्रः इतिहासः हिन्दीभाषायां मया प्रणीतः। आधुनिक संस्कृतसाहित्यस्य समग्रः इतिहासः 4 खण्डेषु मया प्रणीतः, येन आवैदिककालात् अस्माकं 21 शतकं यावत् यत् संस्कृतसाहित्यं वर्तते तस्य ज्ञानं अस्य ग्रन्थस्य अध्ययनेन भवितुं शक्यते। किन्तु आधुनिकस्य संस्कृतसाहित्यस्य कृते पृथक् मया ग्रन्थः प्रणीतः। छात्राः प्रेरणीयाः यत् पुस्तकालयेषु स्थित्वा एतादृशान् ग्रन्थान् यदि ते पठन्ति तर्हि तेषां सामान्यज्ञानमेव वृद्धिं गमिष्यति। अत्र ये महान्तः कवयः अम्बिकादत्तव्यासः वर्तते, आचार्य रेवाप्रसादद्विवेदी वर्तते, मथुरानाथ शास्त्री वर्तते, एते महाकवयः सन्ति। अस्माकं या महाकवीनां परम्परा वर्तते, कालिदासात् भारवे माघात्, तस्यां परम्परायां प्रथमपङ्क्तौ एते निवेशनीयाः कवयः सन्ति। तो तेषां विषये सामान्यज्ञानमेव भवेत् इति प्रथमम् अस्माकं प्रयासः भवेत् इति अस्माभिः तथा प्रयासः
एतादृशानां ग्रन्थानाम् अध्ययनाय एते छात्राः अस्माकं प्रेरणीयाः। नमो नमः। केन्द्रीयसंस्कृतविश्वविद्यालयपक्षतः समायोजितायाम् अस्यां साक्षात्कारधारायां समवेतानां तत्र भवतां सर्वेषां सुरभारतीसमुपासकानां हार्दं स्वागतं। मित्राणि, अद्य अस्माभिः सह संवादार्थं समुपस्थिताः सन्ति अस्माकं सौभाग्यवशात् न केवलम् एतस्य राष्ट्रस्य अपि तु सम्पूर्णेऽस्मिन् संस्कृतजगति लब्धप्रतिष्ठाः आचार्याः, विविधमहाकाव्यानां, नाटकानाम्, उपन्यासानां, कथाग्रन्थानां रचयितारः, अस्माकं वरेण्याः महाकवयः आचार्य राधावल्लभत्रिपाठिमहोदयाः। महोदय, भवतां हार्दं स्वागतं। वयं प्रणतिपूर्वकं विश्वविद्यालयस्य एतस्मिन् कार्यक्रमे भवतां स्वागतं कुर्मः। नमो नमः। उपकृतोऽस्मि, अनुग्रहीतोऽस्मि। महोदय, तत्र भवतः विरचितं बहुविधं साहित्यं, प्रायः पादोनद्विशतं ग्रन्थाः भवद्भिः रचिताः सन्ति। तत्र केचन अभिनवकाव्यालङ्कारसूत्रप्रभृतयः लक्षणग्रन्थाः सन्ति। एवं पुनः लहरीदशकम् इत्यादयः काव्यग्रन्थाः अपि सन्ति। अन्यच्च विक्रमादित्यकथा इत्यादयः उपन्यासग्रन्थाः सन्ति। संस्कृतकवितायाः लोकधर्मीपरम्परा, पुनश्च बहस्मे स्त्री, वाद इत्यादयः विमर्शात्मकग्रन्थाः अपि सन्ति। पुनश्च भारतीयकाव्यशास्त्रस्य आचार्यपरम्परा, संस्कृतसाहित्यस्य अभिनव इतिहासः, आधुनिकसंस्कृतसाहित्यस्य इतिहासः इत्यादयः ऐतिहासिकग्रन्थाः अपि तत्र सन्ति। बहवः सम्पादनात्मकग्रन्थाः अपि भवद्भिः रचिताः। नाटकानि रचितानि। आधुनिककाव्यविधासु अपि भवद्भिः बहुविधाः रचनाः कृताः। एतासु सर्वासु विधासु कस्यां विधायां कविः, लेखकः, तत्र भवान् आत्मनः सम्पूर्णाम् अभिव्यक्तिं स्वीकरोति? कुत्र सारल्यं सहजं प्रतिभाति? यथा अहं मन्ये सम्पूर्णा अभिव्यक्तिः इदानीं यावत् कुत्रापि न जाता। सम्पूर्णा अभिव्यक्तिः जायेत इत्यस्यैव कृते प्रयासः वर्तते, इत्यस्यैव कृते रचनायाः सर्वा प्रवृत्तिः भवति। समग्रं यदि आत्मभूतं तत्त्वं यदि निश्चन्दनं प्राप्नुयात् तर्हि परिपूर्णता अनुभूयेत। किन्तु तादृशी परिपूर्णता इदानीं यावत् नानुभूता। आनन्दः अनुभूयते, एकां रचनां कृत्वा आनन्दः अनुभूयते, किन्तु पुनरपि जागर्ति शिश्रक्षा किञ्चित् अपूर्णता वर्तते इति कृत्वा अन्यां रचनां ग्रहीतुम्। अत एव कस्यां विधायां परिपूर्णता प्राप्ता इति तु सर्वथा वक्तुं न शक्नोमि। क्वचित् गद्यलेखने महान् आनन्दः अनुभूयते। तत्र वक्तुं शक्यते यत् कस्याञ्चित् रचनायां पूर्णता अनुभूता। मानवी इति उपन्यासः यः प्रणीतः, अस्य उपन्यासस्य आङ्ग्लभाषायामपि अनुवादः समागतः, हिन्दीभाषायामपि अनुवादः प्रकाशितः। अत्र महान् आनन्दः मया प्राप्तः अस्य उपन्यासस्य रचनाकाले। पुनरपि यदि क्वचित् पठामि तर्हि मया तत्र आकर्षणम् अनुभूयते। प्रायशः स्वकीया रचना पुनः नैव पठामि, पुनः पठितुं प्रवृत्तिर्न भवति। यद् लिखितं तत् गतं, नवीनम् इदानीं करणीयं, पाठकेभ्यः समर्पितम्, इदानीं तत्र मम कृते किञ्चित् नास्ति। किन्तु अत्र अस्यां रचनायां क्वचित् पुनरपि पिपठिषा भवति इति कृत्वा अत्र अस्यां रचनायां परिपूर्णता जाता। अन्यत्र कविचरितामृतं, सौभाग्यनूपुरम् इति महाकाव्यद्वयं प्रणीतं, तत्रापि परिपूर्णता अनुभूता। किन्तु तथापि यतोहि साहित्यिकं जीवनं तु न मम परिपूर्णतां गतं, समाप्तिं गतम्। अत एव साकल्येन समग्रा परिपूर्णता अनुभूता। इतः परं किमपि न करणीयं मया इति एतादृशः अनुभवः न भवति। अत एव अन्यत् नवीनं रचयामि इत्येव वक्तुं शक्नोमि। प्रेक्षकाः अस्माकम् इदमपि जानीयुः यद् मानवी इति उपन्यासस्य कृते साहित्य अकादमी द्वारा, यतोहि बालेभ्यः रचितः एषः उपन्यासः साहित्य अकादमी द्वारा पुरस्कृतः उपन्यासः अस्ति।
पुनश्च आचार्याः भवद्भिः कविचरितामृतम् इति महाकाव्यस्य उल्लेखः कृतः। महर्षि वाल्मीकेः चरितम् अवलम्ब्य एतद् महाकाव्यं भवद्भिः रचितं। पूर्वं कदाचित् वाल्मीकिचरितम् इति अभिख्या भवद्भिः कृता आसीत्, अनन्तरं पुनः कविचरितम् इति। किमत्र एतस्मिन् महाकाव्ये महर्षि वाल्मीकिं प्रतिनिधीभूतं संस्थाप्य वस्तुतः कवेः चरितमेव अत्र प्रकाशितम् अस्ति वा इति वयं ज्ञातुम् इच्छामः। किं तत्र भवतः सङ्कल्पना अस्ति? कवेश्चरितम् अत्र प्रकाशितम् उपन्यास एतन् महाकाव्यं वर्तते, विपुलकायं महाकाव्यं वर्तते, 64 सर्गात्मकं महाकाव्यमेतद् वर्तते। यथा भवद्भिः उक्तं यद् वाल्मीकिचरितमिति नाम्ना पूर्वं प्रणीतमासीत्, पूर्तिमपि नीतं, किन्तु तत्र मम सन्तोषः नैव अजायत इति कृत्वा पुनः पुनः परिष्कारः तत्र विहितः। यादृशी परिकल्पना आसीत् कविचरितस्य सा साकारतां तथा न गता इति कृत्वा सर्वथा नवीनमेतद् रचितं मया। अन्यच्च कारणं यथा मया प्रस्तावनायाम् अत्र स्पष्टीकृतं यत् तद् अनुरोधवशात् लिखितमासीत्। मम शिष्यभूता आसन् इन्द्रमोहनसिंहवर्याः आचार्याः आसन् तत्र पञ्जाबी विश्वविद्यालये पटियाला नगरे। तेषाम् अनुरोधः आसीत् यद् वाल्मीकिचरितं महाकाव्यं प्रणीय मह्यं देयम् अहं प्रकाशयामि। तेषां वाल्मीकिसमाजेन कश्चन सम्बन्धः आसीत्। महती संस्था वाल्मीकिसमाजस्य तत्र पञ्जाबनगरे वर्तते, तो तेषां तत्र तथा सम्पर्कः आसीत्, किन्तु ते अनन्तरं दिवङ्गताः। मया विरच्य तेभ्यः प्रेषितमपि। तेषाम् अनुरोधः मया रक्षितः। ते शिष्यभूताः आसन्, सागरविश्वविद्यालये मम छात्राः आसन्। भवद्भिः पूर्वं साक्षात्कारः गृहीतः, तत्र इन्द्रमोहनसिंहस्य नाम मया विस्मृतम्। असौ अपि सागरविश्वविद्यालयस्य छात्रः। सरदारः आसीत्। सरदारः मह्यम् अत्यन्तं रोचन्ते। ते अत्यन्तमेव हास्यपरायणाः भवन्ति, आनन्दमूर्तयः भवन्ति। अयम् इन्द्रमोहनसिंहस्तु अत्यन्तमेव सज्जनः आसीत्, विद्वान् आसीत्, कविरपि आसीत्। तस्य अनुरोधवशात् तद् वाल्मीकिचरितं प्रणीतम्। अत एव अनुरोधरक्षा तत्र मया कृता। काव्यत्वं तु तत्र आसीदेव, पूर्वं वितरितमपि। ये रसिकाः श्रद्धया आसन् तेषां कृते दर्शितं, तैः पठितं, तैः श्लाघः कृता, किन्तु तथापि मम पूर्णतया परितोषः नैव जातः। कविचरितामृतमहाकाव्ये परिकल्पना किञ्चित् भिन्ना, किञ्चित् अपूर्वा वर्तते इत्यपि वक्तुं शक्यते। यथा राजशेखरेण उक्तं यद् कविवचनायत्ता च लोकयात्रा इति तत्र काव्यमीमांसायां तेन उक्तं। तो काव्येन अस्माकं जीवनं निर्धार्येत। कविवचनायत्ता लोकयात्रा सैव च निःश्रेयसमूलं, सा निःश्रेयस प्राप्तिं कारयति इत्यपि राजशेखरेण तत्र उक्तं। तो रामस्य समग्रं जीवनं वाल्मीकि गुरुरूपेण निर्धारयति, न केवलं काव्यरचनां करोति, किन्तु रामस्य जीवनेपि वाल्मीकिः तत्र भूमिका काचन वर्तते इति सूत्राणि वाल्मीकिरामायणादेव मया कानिचित् गृहीतानि। वाल्मीकिः स्वयमेव सर्वथा सुस्पष्टं स्वकीयां भूमिकां नैव वक्ति, किन्तु यथा मार्गनिर्देशः कृतः चित्रकूटं प्रति गन्तव्यं, तत् अनन्तरं च सीता यदा निर्वासिता रामेण तथा वाल्मीकिना रक्षिता, अतः कश्चन अत्यन्तमेव गहनः गूढः सम्बन्धः रामवाल्मीक्योः वर्तते इति सूत्रं मया वाल्मीकिरामायणात् गृहीतं। तो तत्र कवेः रचना एकस्मिन् स्तरे प्रचलति, व्यावहारिकं जीवनं रामस्य यद् वर्तते तत्रापि वाल्मीकेः भूमिका प्रचलति। वाल्मीकिः गुरुः वर्तते रामस्य तत्र दशरथः आकारयति। एतत् सूत्रं मया वाल्मीकिरामायणादेव गृहीतं, यद् वाल्मीकिः कथयति यद् दशरथः मम मित्रं वर्तते। तो मैत्री कदा सञ्जाता इति तो कथा तथा मया पल्लविता, यद् गुरुकुले वसिष्ठस्यैव आश्रमे वाल्मीकिः अधीयानः वर्तते, तत्र एव स्नातकः दशरथोऽपि वर्तते। उभयोर्मैत्री तत्र अत्यन्तमेव सुदृढा मैत्री उभयोर्जायते। तो एतानि सूत्राणि आदाय तत्र वाल्मीकेः भूमिका यद् ऐतिहासिकं रामायणं वर्तते तत्रापि मया विस्तारिता। अनन्तरं च रामायणस्य प्रणयनं कथं जातं, वाल्मीकेः जीवनमपि कथं तत्र बाल्यकालं कथं जन्म, कैशोर्यं, कथं च कवितायाः आविर्भावः, कथं शिक्षादिग्रहणम् इति सर्वं तत्र प्रणीतं।
तो एतत् कवेः जगता सम्बन्धः इति एकम् अत्र कथनीयं वर्तते, एकः अभिप्रायः वर्तते। अन्यच्च एतत् काव्यं यथा मया उक्तं शास्त्रकाव्यपरम्परा काचन वर्तते। तो अत्र काव्यशास्त्रस्य सिद्धान्ताः अपि यथा यथा काव्यरचना वाल्मीकेः भवति, यथा यथा रामस्य जीवनं विकसितं भवति, तेन साकं काव्यसिद्धान्ताः अपि यथा भट्टिकाव्ये व्याकरण अष्टाध्यायी तत्र व्याख्याता उदाहरणीकृता श्लोकैः, तथैव अत्र अन्यैव धिया अन्यैव दृष्ट्या काव्यशास्त्रसिद्धान्तः काव्यशास्त्रसिद्धान्तानां कथं विकासः तेन साकं भवति। तो लक्षण ग्रन्थोऽपि अयं सञ्जायते तद्धिया इति कृत्वा एतादृशी रचना इयं काचन वर्तते। इदानीं सद्य एव नाट्यशास्त्रस्य एतस्य प्रकाशनं सम्पूर्णस्य नाट्यशास्त्रस्य भवद्भिः प्रकाशनं कृतं। पूर्वतः एव नाट्यशास्त्रस्य बहुविधाः अनुवादाः उपलब्धाः सन्ति। तर्हि तेषु अनुवादेषु विद्यमानेषु सत्सु अपि किमर्थं वयं पुनः उपक्रमः भवद्भिः कृतः इत्युक्ते का तत्र न्यूनता आसीत् पूर्ववर्तिषु अनुवादेषु? नाट्यशास्त्रस्य अध्ययनम् अहं प्रायशः 50 वर्षेभ्यः करोमि। तत्र हिन्दी अनुवादः समग्र हिन्दी अनुवादस्तु बाबूलालशुक्लशास्त्रिणां वर्तते। अनुवादाः अधिकाः न सन्ति। सम्पूर्णः हिन्दी अनुवादः प्रायशः एकस्यैव पण्डितस्य वर्तते। आङ्ग्लभाषायां केचन अनुवादाः सन्ति, किन्तु तेभ्यः सन्तोषः मम न अभवत् इति। यतोहि नाट्यशास्त्रे दुरूहानि स्थलानि बहूनि सन्ति। अभिनवगुप्तस्य अभिनवभारतीं पाठं क्वचित् स्पष्टता भवति। तत्र ये अनुवादाः सन्ति तैः शाब्दिका अनुवादः कृतः, पारिभाषिकस्य शब्दस्य तैः अभिप्रायः नैव अवगतः इति अनेकत्र अनुवादेषु मया दृष्टम्। अन्यच्च नाट्यशास्त्रं नाम नटानां कृते लिखितो ग्रन्थः, प्रयोक्तॄणां कृते लिखितो ग्रन्थः। मूलतया नटानां शिक्षया इदं शास्त्रं प्रणीतं, कविनटशिक्षयैव शास्त्रमिदं वर्तते इति अभिनवगुप्तः अभिप्रैति। तर्हि ये अनुवादकाः सन्ति ते प्रायोगिकं यत् स्वरूपं वर्तते, रङ्गमञ्चस्य या विधा वर्तते, तया विधया साक्षात् परिचिताः न सन्ति, ते प्रयोक्तारः न सन्ति। तो एतत् यथा आयुर्वेदशास्त्रं चरकसंहिताया अनुवादं करोति, किन्तु स्वयं वेद्यो नास्ति, औषधिः न जानाति, तर्हि अनुवादे स्खलनं भवितुमर्हति। एवं सञ्जायते। तो मम प्रयोगपरम्परया अपि कश्चन सम्बन्धो वर्तते, प्रयोक्तृभिः सम्पर्कोऽपि मम वर्तते इति कृत्वा प्रयोक्तॄणां कृते अवबोधः यथा जायेत। यतोहि नटानां कृते प्रयोक्तॄणां कृते लिखितोऽयं ग्रन्थः वर्तते, तो ते एतदधीत्य कथं प्रयोगाः साधु करणीयाः इति ते अवजानन्तु। किन्तु ये अनुवादाः इदानीं सन्ति तेषाम् अध्ययनं क्वचित् विद्वद्भिः क्रियतां नाम, किन्तु ये प्रयोक्तारः सन्ति, नाट्यप्रयोक्तारः सन्ति, नाट्यशास्त्रस्य नाट्यविद्यालयेषु यथा अध्यापनं भवति तत्र तु नाट्यशास्त्रं समग्रं न अध्याप्यते। एतदेव कारणं वर्तते तस्य यद् अनुवादः समीचीनः न प्राप्यते। मया यदा संक्षिप्तनाट्यशास्त्रं प्रकाशितं सानुवादं, तदा राष्ट्रीयनाट्यविद्यालयेन तत् पाठ्यक्रमे निर्धारितं। यतोहि तद्धिया कृतं यत् ये प्रयोक्तारः तेपि अवजानीयुः, तेपि बुद्धिरन्। अत एव समग्रस्य नाट्यशास्त्रस्य अनुवादः जिज्ञासूनां कृते, अन्यभाषाणां ये नाट्यशास्त्रं प्रति जिज्ञासां धारयन्ति तेषां कृते, विशिष्य च ये नाट्यप्रयोक्तारः सन्ति, ये भारतीयरङ्गमञ्चस्य स्वरूपं प्रायोगिकं स्वरूपं ज्ञातुम् इच्छन्ति, तेषां कृते तद्धिया एष अनुवादः मया विहितः। समग्रः अनुवादः एकस्मिन्नेव ग्रन्थे प्राप्येत इति उपादेयता वर्तते। चित्राणि अत्र प्रदत्तानि सन्ति अवबोधाय अभिनयहस्तानां, ये नाट्यमण्डपानाम् अपि चित्राणि दत्तानि, स्थानकानां चित्राणि दत्तानि। तेन प्रायोगिकं स्वरूपं भारतीयरङ्गमञ्चस्य नाट्यस्य च अत्र यथा स्पष्टीभवतु तथा यत्नः विहितः। अन्यच्च अभिनवभारतीया टीका वर्तते आचार्य अभिनवगुप्तपादानां।
तस्या टीकायाः आधारं गृहीत्वा यत्र यत्र टिप्पण्यः अपेक्षिता प्रतीता भवन्ति स्म तादृश्य टिप्पण्यः अत्र प्रतिश्लोकं दत्ताः सन्ति। प्रतिकारिकां प्रतिश्लोकं अनुवादः कृतः, टिप्पणी सहितः अनुवादः कृतः, अभिनवभारती यत्र समाश्रिता इति विशेषः वर्तते अस्य कार्यस्य। नाट्यशास्त्रमवलम्ब्य भवतां दीर्घकालिकः अनुभवः अस्ति। समाजे बहुत्र बहुषु व्याख्यानेषु बहुविधपुस्तकेषु नाट्यम् इति काचित् पत्रिका अपि भवतां बहुकालपर्यन्तं तस्याः सम्पादनं कृतम्। एवं संस्कृतपत्रिकाणां सम्पादनस्य भवतां दीर्घानुभवः अस्ति, दीर्घकालिकः अनुभवः अस्ति। इदानीम् अपि संस्कृतपत्रिकाः काश्चन प्रकाश्यमाणाः सन्ति। संस्कृतपत्रिकाणां या स्थितिः अस्ति इदानीं, यावन्तः पाठकाः सन्ति, किम् एतत् चित्रं भवतः सन्तोषाय अस्ति वा अथवा अत्र इतोपि किमपि करणीयं विद्यते? सर्वथा सन्तोषाय तु न वर्तते। यादृशी स्थितिः संस्कृतपत्रिकाणां वर्तते। उत्साहः वर्तते, ये सम्पादयन्ति प्रकाशयन्ति तेषाम् उत्साहः वर्तते, सेवाभावना वर्तते, निष्ठा वर्तते तेषां। संस्कृतेपि पत्रिका प्रचलतु इति भावनया क्वचित् प्रकाशनं भवति, किन्तु तत्र सामग्री तथा उत्कृष्टा न भवति, सामग्री तथा अस्माकम् आकर्षणपदं न लभते, क्वचित् पृष्ठपेषणं भवति। संस्कृते विलक्षणं यद् भवितुमर्हति तत् तथा तत्र न अवलोक्यते। भव्यपत्रिका सचित्रा भवन्ति, रम्यानि चित्राणि भवन्ति, किन्तु अन्यासु भाषासु सहजं यद् उपलभ्यते तदेव यदि संस्कृतपत्रिकाद्वारेणापि दीयते तर्हि किं नाम नावीन्यं तत्र। यथा वृत्तपत्रेषु क्वचित् भोजननिर्माणविधि रेसिपि यत् क्वचित् दीयते, तो एतद् संयावनिर्माणम् इति कृत्वा संस्कृतपत्रिकायां मया तत्र भोजननिर्माणस्तम्भः वर्तते, तत् संयाव इति हल्वा निर्माणं कथं करणीयम् इति तत्र लिखितं। तत्र किं नवीनं यत् सर्वैः सहजं ज्ञायते तदेव संस्कृतमाध्यमेन यदि प्रदीयते तर्हि तस्य पाठकस्य भाषाज्ञानं भवतु, किन्तु ज्ञानं तु न भवति, नवीना सूचना तु न प्राप्यते, नवीनः आनन्दस्तु न तथा तस्य अधिगमः जायते। अतएव सामग्री मौलिकी उत्कृष्टा च भवतु तथा प्रयत्नः स्यात्। विश्वस्तरीयं साहित्यं संस्कृतपत्रिकासु भवेत् इति तादृशः प्रयत्नः क्रियेत इत्येव केवलं मम अभिप्रायः वर्तते। ये भारतीयसाहित्यस्य उत्कृष्टाः प्रणेतारः सन्ति, साहित्यकाराः सन्ति, तेषां साहित्यम् अनूद्य प्रकाशितं भवेत्। तत्तुल्यं साहित्यम् अस्माकं नवीनं यत् आधुनिकदृष्ट्या विरचितं साहित्यं वर्तते संस्कृते, तत् साहित्यं सर्वोत्तमस्य भारतीयसाहित्यस्य तुलाम् आरोहेत इति एतादृशं साहित्यं पत्रिकासु आनेयम् इति किञ्चित् तथा न दृश्यते इति कृत्वा अपूर्णता अनुभूयते। संस्कृतपत्रिकाणां पाठकानाम् अपि संख्या अतीव न्यूना वर्तते। एतत् चित्रं कथं परिवर्तितं भवेत्, देशे कथं पाठकानां संख्या अभिवृद्धिः भवेत्? इयम् अस्माकमेव न्यूनता वर्तते, अस्माकमेव दुर्बलता वर्तते। शिक्षणसंस्थासु छात्राः पत्रिकाणाम् अध्ययनाय अस्माभिः प्रेरणीयाः। पुस्तकालये ते छात्राः गच्छन्तु, नवीनपत्रिकाणाम् अध्ययनं कुर्वन्तु इति गुरुवः तान् प्रेरयन्तु। गुरुवः स्वयमपि कदाचित् नवीनसंस्कृतपत्रिकाणाम् अध्ययनं न कुर्वन्ति, छात्राः अपि तैः तथा प्रेरिताः न भवन्ति इति कृत्वा पत्रिका उपेक्षिता भवन्ति। वयं स्वयमपि पत्रिकायाः सदस्यतां गृहीत्वा पत्रिकां नैव गृहे स्वीकुर्मः। इयं प्रवृत्तिर्वर्तते संस्कृतजगति, तो संस्कृतपत्रिकाः उपेक्षिताः भवन्ति। इयम् उपेक्षा अस्माभिः दूरीकर्तव्या। तो ये शिक्षणसंस्थानां ये नेतारः सन्ति, आचार्याः सन्ति, ते विचार्य तथा प्रयासं कुर्युः यत् विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु संस्कृतपत्रिकाः आगच्छन्तु, तासां पत्रिकाणाम् अध्ययनं भवेत्, छात्राः तान् पठन्तु इति गुरुवः आचार्याश्च छात्रान् प्रेरयन्तु इत्येव तत्र उपायः भवितुमर्हति। समस्या इयं वर्तते यत्
सामग्री या अन्यासु भाषासु सहजं प्राप्यते सैव सामग्री यदि संस्कृतपत्रिकासु लभ्यते तर्हि आकर्षणं न स्यात्। मम गृहे पत्रिकाः द्वित्राः संस्कृतपत्रिकाः आगच्छन्ति, अहं पृष्ठानि परिवर्तयामि, अद्वितीयं किमपि तत्र यदि कस्मिंश्चित् पृष्ठे प्रतीयते तर्हि अहं पठामि, अन्यथा किमर्थं पठामि। केवलं भारतीयपत्रिकाया जयपुरात् निस्सरति तत्र कलानाथशास्त्रिणा ग्रन्थसमीक्षणं कुर्वन्ति, नवीनः ग्रन्थः कश्चन प्रकाशितः तस्य सम्यक् ते समीक्षां कुर्वन्ति अथवा सूचनां तु तत्र विवरणं तु तत्र दीयते एव, तेन नवीनं ज्ञानं किमपि प्राप्यते। अन्यथा सर्वत्र किमपि तथा न प्राप्यते यथा अन्यत्र अस्माकं ज्ञानं वर्तते। हिन्दी जगति हंस पत्रिका अस्ति, हा तथा एकं स्तरम् अस्ति तथा संस्कृतजगति कापि पत्रिका कस्यापि पत्रिकायाः नाम वक्तुं शक्यते वा? तत्र संस्कृतप्रतिभाया निरसरति स्म पूर्वं आचार्यवर्याणां वी राघवन महोदयानां सम्पादनकाले, तेषां सम्पादनकालः संस्कृतप्रतिभायाः यः वर्तते स तु संस्कृतपत्रिकारितायाः इतिहासे वी राघवन युगः इति व्यपदिष्टः। तैः सम्यक् सा पत्रिका निस्सारिता, तेषां सम्पादने तस्याः स्तरः अत्यन्तमेव उत्कृष्टः अभवत् इति। तस्यां पत्रिकायामपि यदा अहम् MA कक्षायाम् आसं, शोधकार्यं कुर्वामि स्म वा, तदा मया स्वकीयाः लेखाः कथाः वा प्रेषिताः, तस्याः पत्रिकायाः अध्ययनम् अहं करोमि स्म, तेन अहं जानामि। अनन्तरं च दूर्वा पत्रिका मध्यप्रदेशसंस्कृतकादम्या यदा आचार्यवर्याणां भास्कराचार्यत्रिपाठिनां सम्पादने निर्गता, मयापि कानिचित् वर्षाणि तस्याः सम्पादनं कृतं। तत्र विश्वसाहित्यविशेषाङ्कः, गजल्विशेषाङ्कः इति विशेषाङ्काः निस्सारिताः, विश्वस्य सर्वश्रेष्ठानां कवितानाम् अनुवादाः तत्र प्रकाशिताः। तस्याः पत्रिकायाः अपि स्तरः एकस्मिन् कालावधौ अत्यन्तमेव उत्कृष्टः अभवत्। एवं सम्पादकः कः वर्तते इति निर्धारितं कुरुते, पत्रिकायाः स्तरः कीदृशः भवति इति। सम्पादके दिवङ्गते वा सम्पादके निवृत्ते वा अन्य कश्चन सम्पादयति तर्हि तथा स्तरः न भवति इत्यपि क्वचित् भवति। सम्भाषणसन्देशः सम्यक् निस्सरति, तत्र कन्नडभाषायाः उत्कृष्टकथाकृतीनाम् अनुवादाः प्रकाश्यन्ते, पठनीया पत्रिका वर्तते। द्वित्राः अन्यापि पत्रिकाः तादृश्यः सन्ति। तु सर्वथा शोचनीया स्थितिस्तु नास्ति, किन्तु इतोपि अधिकतरं किञ्चित् तत्र सम्पादनीयं भवति, करणीयं भवति, येन संस्कृतपत्रिकायाः अधिकतरम् आकर्षणपदं गच्छेयुः इत्येव केवलं कथनीयम्। अन्यच्च इति भवतां कश्चन उपन्यासः, तस्यैव ज्ञानपीठद्वारा और फिर इति नाम्ना हिन्दी अनुवादः। अन्यच्च इति उपन्यासे नायकस्य विशाखस्य यत् जीवनम् अस्ति तत् किं लेखकस्य जीवनेन सह सम्बद्धम् अस्ति वा, अथवा लेखकः तत्र आत्मनः अभिव्यक्तिं करोति? एतत् क्वचित् भवति, यद् अस्माकं यत् पात्रं वर्तते, कथायाः नायको वा वर्तते, तत्र आत्माभिप्रायसङ्क्रान्तिं गच्छति, किन्तु शनैः तद् अतिक्रान्तं कृत्वा तदतिक्राम्य पात्रं स्वयं विकसति इत्यपि भवति। विशाखस्य जीवनं वर्तते या जीवनयात्रा वर्तते, तत्र उपन्यासकर्तुः मनोभावाः सङ्क्रान्ताः, उपन्यासकर्तुः व्यक्तिगताः अनुभवाः केचन सङ्क्रान्ताः स्युः, किन्तु तत्सर्वम् अतिक्राम्य असौ अन्यस्यां भूमिकायां याति इति अस्माभिः अवलोक्यते। यतोहि तत्र आदिभौतिकं जीवनम्, आदिदैविकं जीवनम्, आध्यात्मिकं च जीवनम् इति लोकत्रययात्रा, मध्यदेशात् यात्राम् आरभ्य तत्र कश्मीरं प्रति गमने तस्य या यात्रा वर्तते, तेन तस्य यः विकासः भवति, तेन असौ स्वकीयं प्रणेतारम् अतिक्रामति इत्येव अहं वक्तुं शक्नोमि। इत्युक्ते महोदय, इदानीं न केवलं संस्कृतजगति, हिन्दीसाहित्यजगति अपि लेखकेषु, वरेण्यलेखकेषु भवतां नाम सर्वे स्वीकुर्वन्ति। इदानीम् अस्माकं प्रश्नः अस्ति, यदि किं हिन्दीसाहित्यजगति ये विमर्शाः प्रचलन्ति
तेषां विमर्शाणां प्रभावः किं भवतां संस्कृतस्य लेखने अपि समायाति वा? पुनश्च बहवः पूर्वपक्षाः ततः संस्कृतं प्रति आगच्छन्ति, येषां समाधानं भवद्भिः क्रियमाणम् अस्ति। यथा बहस् में स्त्री इति स्त्रीविमर्शदृष्ट्या एव कदाचित् एषः प्रश्नः उपस्थापितः स्यात्, यस्य समाधाने भवद्भिः सः ग्रन्थः रचितः। इदानीं भवन्तः सन्ति, ते प्राप्ते पूर्वपक्षे खण्डनं कुर्वन्ति, किन्तु तादृशी एका परम्परा अपि अग्रे संस्कृतसाहित्ये भवेत् यत्र लेखकाः एतादृशं कार्यं कुर्युः। इदानीं हिन्दीसाहित्ये अथवा अन्यभाषासाहित्यं यत्किमपि अस्ति, तेन सह संस्कृतसाहित्यस्य यः संवादः प्रचलति, तत्र भवतां भूमिका कीदृशी अस्ति इति किञ्चित् वयं ज्ञातुम् इच्छामः। तत्र अहम् एतद् मन्ये यद् विविधभाषासु रचनापाटवं तु अत्यन्तम् उपकारकं भवति। राजशेखरोऽपि काव्यमीमांसायां कथयति यद् एकस्यां भाषायां यः कवयति स तु कविः, किन्तु बहुषु भाषासु यः कवयति स महाकविः। बहुभाषा प्रावीण्यं तत्र रचनाकारस्य शक्तिं जनयति, यतोहि एकस्यां भाषायां रचनाप्रवणता अन्यस्यां भाषायां रचनाप्रवणताम् उपकरोति। उभयोः कार्योपकारकभावः परस्परं भवति। तो संस्कृते अहं कवयामि, कथा वा लिखामि, हिन्दीभाषायामपि अहं रचनां करोमि इति भाषयोः या रचनाप्रवृत्तिर्वर्तते, तेन हिन्दीभाषा मम संस्कृतलेखनं क्वचित् उपकरोति, संस्कृतलेखनं मम हिन्दीभाषायां रचनाम् उपकरोति। यतोहि संस्कृतस्य समृद्धिर्वर्तते, परम्परा वर्तते, सा हिन्दीभाषायाम् अवतरति। हिन्दीभाषायाः रचनासु यः आधुनिकः बोधः वर्तते, नवीना दृष्टिर्वर्तते, सा संस्कृते अवतरेत् इति प्रयत्नम् अहं करोमि। अत एव नानाभाषासु लेखनप्रावीण्येन तत्र किञ्चित् वैचित्र्यम् आगच्छति रचनासु इति अहं मन्ये। किन्तु तत्तद् भाषायां यद् वैशिष्ट्यं वर्तते, या परम्परा वर्तते, तद् वैशिष्ट्यमपि रक्षितं भवति इति उभयमपि सत्यं वर्तते। अत एव मया हिन्दीसाहित्ये नवीनाः ये विमर्शाः आरब्धाः, तान् आदाय संस्कृते तेषां सङ्क्रान्तिर्विहिता इत्यपि सत्यं। जनतालहरी मया प्रणीता, रोटिकालहरी मया प्रणीता। तो संस्कृते तु अन्येन केनापि रोटिकालहरी तु न लिखिता, जनतालहरी अपि तथा न लिखिता। ये भावाः तत्र अभिव्यक्तिं गताः सन्ति, तो इयं या जनतान्त्रिकी भावना वर्तते, अथवा सामान्यजनतायाः ये अनुभूतयः सन्ति, ये जनाः निम्नवर्गीयाः जनाः सन्ति, तेषां या अनुभूतयः, तेषां जीवनस्य या समस्याः वर्तन्ते, ते तथा संस्कृतेऽपि चित्रिताः स्युः यथा आधुनिकभाषाणां साहित्ये निरूप्यन्ते इति तथा प्रयत्नः मया कृतः। संस्कृते या समृद्धिर्वर्तते, भाषायाः या समृद्धिर्वर्तते, सा हिन्दीरचनायाम् अवतरेत् इत्यपि क्वचित् मम प्रयासः वर्तते। संस्कृतस्य बहवः अभिप्रायाः मम कथासु, हिन्दीभाषायाः कथासु सङ्क्रान्ताः सन्ति। यथा नाट्यशास्त्रे पूर्वरङ्गं वर्णितं, तो मम पूर्वरङ्ग इति कथैव वर्तते। तो आधुनिकी या हिंसा समस्या वर्तते, सा तस्यां कथायां निरूपिता, किन्तु पूर्वरङ्गस्य अभिप्रायः तत्र गृहीतः वर्तते। तो संस्कृतस्य परम्पराः आधुनिकभावोदसंवलित हिन्दीभाषा रचनायां प्रतिफलन्तु, और आधुनिकभाषाणां साहित्यस्य यद् नावीन्यं वर्तते तद् अस्माकं पारम्परिकरीत्या विरचितासु संस्कृतरचनास्वपि उद्गच्छेत् इति उभयोः परस्परम् कार्योपकारकभावमहं मन्ये। इदानीं विक्रमादित्यकथा इति उपन्यासे यदा वयम् उपन्यासं पठामः, एवम् अस्माकं भवति यत् आचार्यप्रसाद द्विवेदी महोदयस्य पुनर्नवा इव तत्र भाषा प्रयुक्ता अस्ति। क्वचित् एवं यथा संस्कृतकवेः तत्र भवतः लेखने संस्कृतकवितां प्रभावः स्वाभाविकः एव, एवं हिन्दीलेखकानामपि केषाञ्चन तत्र प्रभावः अस्ति वा इति अन्यः विषयः। सहसा वक्तुं न शक्यते, यतोहि प्रभावः क्वचित् परोक्षरूपेण प्रतिफलति, गहनरूपेण प्रतिफलति,
शैल्यां परोक्षरूपेण आगच्छति। कदाचित् क्वचित् शरच्चन्द्रस्य शैली, क्वचित् प्रेमचन्दस्य शैली मम हिन्दीकथासु, मम संस्कृतकथासु आगता स्यात् इति मन्ये। किन्तु सायासम् अनुकरणं कृत्वा मया नैव आनीता, यतोहि प्रेमचन्दस्य उपन्यासः पठिताः, शरच्चन्द्रस्य साहित्यं पठितम्, अत एव तस्य प्रभावः प्रच्छन्नरूपेण ये अन्तर्मानसे गुम्फिताः सन्ति ते लेखनकाले स्वतः अनायासं तत्र सङ्क्रामन्ति इति तु भवति, किन्तु प्रभावः प्रत्यक्षं प्रतिफलितः इति अहं वक्तुं नैव शक्नोमि। क्वचित् एतदपि अहं ये अनुसन्धातारः सन्ति तेषां दायित्वं वर्तते। मत्साहित्यमधिकृत्य बहुभिः अनुसन्धानं कृतं, किन्तु ते एतादृशं परीक्षणं न कृतं, तैः पृष्ठपेषणं प्रायशः क्रियते। तो यदि शरच्चन्द्रस्य कश्चन आभाणकः किञ्चित् वाक्यं वा साक्षात् प्रतिफलितं स्यात्, मया तु न तत्र तथा अवधानं दत्तं, किन्तु अनुसन्धातॄणाम् एतत् कार्यं वर्तते, ते गवेषयन्तु यदि एतादृशं किमपि जातम्। अतः अहं तत्र सहसा वक्तुं न शक्नोमि यत् साक्षात् प्रभावो मया कस्यचित् हिन्दीरचनाकारस्य गृहीतः स्यात्, किन्तु एतत् अपि सम्भाव्यते यत् कदाचित् क्वचित् प्रभावः प्रतिफलितः स्यात्। मया तथा न जागरूकतया सावधानं वा रचनाप्रक्रियायाम् एतत् स्वयं समीक्षितं यत् प्रभावः आगतः इति अहं वक्तुं शक्नोमि। किन्तु हिंदी आवाणका मया अन्यैश्च कथाकर्तृभिः बहवः, यथा गुड़ गोबर हो गया इति हिन्द्यां कथयन्ति, सर्वं गुणं गोमयायितम् इति किमपि तथा एतादृशः परश्शतम् आवाणकाः मया हिन्दीभाषायाः संस्कृते आनीताः। तैस्तु अस्माकं रचना रुचिकरी भवति। नवीनानाम् आवाणकानाम् अन्यासु भाषासु ये सन्ति तेषां यदि अस्माभिः संस्कृते उपादानं क्रियते, एतत् मया कृतम्। मालवीक्षेत्रस्य अपि प्रभावः अस्ति वा साहित्ये क्वचित्, मालवीभाषायाः अथवा एतस्य क्षेत्रस्य? मालवीभाषायाः प्रभावः तथा कदाचित् न स्यात्, यतोहि मालवक्षेत्रे जन्म लब्ध्वा अहं प्रवासी प्रायशः अभवम्। क्वचित् क्वचित् अहं यथा औट्सैडर् इति कथ्यते, अहं बहिर्गतः आगन्तुकोऽस्मि इति प्रतीयते। यतोहि बाल्यं व्यतीतं मालवक्षेत्रे, अनन्तरं च बुन्देलखण्डे कैशोर्यं व्यतीतं। BA यावत् अध्ययनं बुन्देलखण्डे कृतं, सागर विश्वविद्यालयात् स्नातकोत्तरपरीक्षा स्नातकोत्तरकक्षासु अध्ययनं विहितं। राजस्थाने सेवा आरब्धा, उदयपुरे पुनरपि सागरं परावर्त्य तत्र सेवा विहिता। अनन्तरं च विदेशेषु बहुधा गतम्। अत एव मालवीभाषायाः मालवीपरिवेशस्य क्वचित् यदि प्रभावः सञ्जातः क्वचित् क्वचित् स्यात् इदानीं, यतोहि मया बहु लिखितम्, अत एव सहसा न स्मर्तुं शक्नोमि यत् कदा क्वचित् किञ्चित् प्रभावः आगतः स्यात्। किन्तु मालवी इति शीर्षकेण कविता मया लिखिता। तत् सा कविता ये समीक्षकाः सन्ति, मम प्रियाः समीक्षकाः सन्ति, तैः प्रशंसिता। तत् एतद् भवति यद् सेवानिवृत्त्यनन्तरं यः कविर्वर्तते सः गृहम् आगच्छति, सेवानिवृत्तः सञ्जातः, सहसा मालवीभाषायाः द्वित्राणि वाक्यानि तस्य मुखान् निस्सरन्ति। तो इयं मालवी कुत्र लुप्ता आसीत्, सेवानिवृत्त्यनन्तरं कथं मन्मुखान् निःसृता इति असौ चकितः सञ्जायते। तो अस्मिन् जागतिके प्रपञ्चे मालवी मया विस्मृता, या मम मातृभाषा संस्कारभाषा आसीत्। सर्वस्मिन् घटाटोपे कार्यव्यापृता, अहं नानाकार्येषु व्यापृतः, तामेव विस्मृतवान् यथा मातरं कश्चन विस्मरति। अनन्तरं च यदा तं घटाटोपं परित्यज्य सेवानिवृत्तः गृहम् आगतः, तदा सहसा अविज्ञातं मालवीभाषायाः वाक्यानि। यदा पत्नीम् अहं, पत्नी अपि तस्यैव मालवप्रदेशस्य वर्तते, तो एतत् सहजं जीवनम् अस्माभिः परित्यज्य कृत्रिमं जीवनं गृहीतं, तो अस्माकं या भाषा सा उज्जिता इति भावमधिकृत्य सा कविता वर्तते। किन्तु मालवीसंस्काराः, मालवीभाषायाः संस्काराः अन्तर्निहिताः सन्ति, ते क्वचित् कदाचित् कुत्रापि किं वयं व्यक्तिं गच्छेयुः। आशास्मः यत् मालवीभाषायामपि एकं काव्यं वा किमपि साहित्यम् अग्रे भवद्भिः रचिष्यते इति। एतत्तु वक्तुं न शक्यते, यतोहि सरस्वत्याः साम्राज्यं वर्तते, अत्र किं कदा किं भविष्यति इति वक्तुं न शक्यते। मया पूर्वम् असकृत् उक्तं यत् महाकाव्यं नैव लेखनीयं, महाकाव्यस्य युगः एव समाप्तः। ये महाकाव्यद्वयं भवति, किमर्थं महाकाव्यं लिखन्ति,
तत्र उपन्यासः नवीनाविधा नवयुगस्य विधा उपन्यासः वर्तते। महाकाव्यानां स्थानम् उपन्यासैः गृहीतम्। अन्यासु भाषासु अपि तथा इदानीं महाकाव्यानां प्रणयनं न भवति, यतोहि महाकाव्यं तत् पुरातनत्वं तत्र सर्वं प्रतीयते। इदानीन्तन बालानां यत् महाकाव्यद्वयं प्रणीतं तत्र उपन्यासशैली उपात्ता इति नवीनं किञ्चित् तत्र आपादितं। तो स्वयमेव उक्त्वा यद् महाकाव्यं नैव लेखनीयं, मयापि महाकाव्यं लिखितम्। अतएव सरस्वत्याः साम्राज्ये कदा किं भविष्यति इति वक्तुं न शक्यते। अतएव कदाचित् मालवभाषायां मालवीभाषायां यदि सहसा स्फुरणं भवति लिखामि तर्हि लेखिष्यामि। इदानीन्तनयुवकाः रील्स् पश्यन्तः भवन्ति। ते निमेषद्वयं केवलं द्रष्टुमिच्छन्ति, श्रोतुमिच्छन्ति। एतादृशम् इदानीं यद् साहित्यम् अस्माभिः रच्यमानम् अस्ति, विशेषतः संस्कृतसाहित्यसन्दर्भे एव चर्चां कुर्मश्चेत् किं तस्य मूल्याङ्कनं कीदृशं भवन्तः कुर्वन्ति? इदानीं यत् साहित्यं रच्यमानमस्ति, किञ्चन साहित्यम् अतीव उत्तमम् अस्ति एव, क्वचित् तु एवम् इदानीं यत् फेस्बुक् अथवा वाट्सेप्, इन्स्टाग्राम् इत्यादि सोशल् मीडिया माध्यमे एकं चित्रं मया स्थापनीयम् इति कृत्वा तत् चित्रं दृष्ट्वा काव्यं रचयित्वा तत्र स्थापयन्ति। इत्युक्ते पादत्राणस्य आकारं दृष्ट्वा तदनुकूलं पादं करोमि इति तादृशी भावना अपि क्वचित् अवलोक्यते। एवं भवति। किम् अत्र भवेत्, कथं मूल्याङ्कनं भवतः विचारान् वयं श्रोतुम् इच्छामः। एतत्तु अन्यासु भाषासु अपि भवत्येव। प्रचुरं साहित्यं तादृशं लिख्यते यद् अवस्कर् मध्ये एव प्रक्षेप्यं भवेत्। संस्कृतेपि प्रचुरं साहित्यं तथा लिख्यते यद् सुरक्षणीयं सङ्ग्रहणीयं न भविष्यति, प्रक्षेप्तव्यं स्यात्। ममापि बहु साहित्यं तथा स्यात् यत् सुरक्षणीयं सङ्ग्रहणीयं स्थायितया महत्त्वपूर्णं न भवेत्। एतद् भवत्येव सर्वासु भाषासु सर्वासु रचनाकारेषु एतद् भवति। यतोहि तादृश्य प्रतिभा इदानीं नास्ति। महतीनां प्रतिभानां कालः अतीतः। कालिदाससदृश्य, बाणभट्टसदृश्य प्रतिभा इदानीं न वर्तन्ते। वयं यस्मिन् युगे वयं कवयामः, रचयामः, तद् युगमेव तादृशं वर्तते यद् अल्पमूल्यात्मकं साहित्यं बहु विरच्यते। एतद् भवति, किन्तु सम्भावना तु वर्तते एव। अहमपि स्वयं वक्तुं न शक्नोमि यद् मम रचनासु कीदृशी रचना अत्यन्तम् उत्कृष्टा स्याद् वा अथवा अत्यन्तमेव निकृष्टा स्यात् इति मूल्याङ्कनम् अहं स्वस्यैव कथं कुर्याम्। अस्य सहसा मूल्याङ्कनं संस्कृते यत्किमपि विरच्यते तस्य सर्वस्य कर्तुं न शक्यते, किन्तु तत्र नैकाः रचनाः एवं विधाः भवन्ति यत् यासु अद्वितीयं किमपि वर्तते। राजेन्द्रमिश्रस्यापि साहित्ये तादृशम् अद्वितीयं तत्त्वं विलसति। हर्षदेव माधवस्य बह्वीषु रचनासु अत्यन्तमेव विलक्षणम् अपूर्वं तत्त्वं किमपि वर्तते, नावीन्यं वर्तते। बहवः तादृशाः रचनाकाराः सन्ति। अत एव संस्कृतसाहित्ये सम्भावना महत्या सन्ति। बहुसाहित्यं पिष्टपेषणात्मकं भवति, तत्र नवीनं किमपि न भवति। ता एव उपमा, ते एव भावाः वर्णनात्मकं वा भवति। बहवस्तु कवयः ये संस्कृते कवयन्ति ते चिन्तयन्ति यत् श्लोकः लिखितः, एतदेव महान् अस्माकं विजयः वर्तते यत् अस्माभिः श्लोकः प्रणीतः। संस्कृते किमपि पद्यात्मकं लिखितं तदेव तेषां कृते अपूर्वं भवति। ते स्वयमेव आत्ममुग्धाः भवन्ति। यतोहि ते अन्यासां भाषाणां साहित्यं जागरूकतया नैव पठन्ति। अन्यासु भाषासु किं भवति, अन्यासां भाषाणां साहित्यं कियद् यात्रां कृतवत् इति ते नैव जानन्ति। तो ये भावाः पुरातनेषु प्रबन्धेषु वर्तन्ते तान् आदाय पुनरावृत्तिं विधाय यदि किमपि विरच्यते तदपि तत्रापि तादृशी प्रौढिर्न भवेत् इति एतत् संस्कृते वर्तमानकाले ये लिखन्ति तेषां साहित्ये बहुधा दृश्यते। किन्तु तत्रापि प्रतिभासम्पन्नाः अपि रचनाकाराः सन्ति, मूल्यवदपि विरच्यते इत्येव वक्तुं शक्यते। मूल्याङ्कनं साकल्येन नैव जातम्, इयं न्यूनता वर्तते। यतोहि संस्कृते
तादृशी समीक्षापरम्परा नैव विकासं प्राप यादृशी समीक्षापरम्परा अन्यासां भाषाणां साहित्ये वर्तते। तत्र आलोचकाः समीक्षकाः सूक्ष्मेक्षिकया कस्यापि साहित्यकारस्य मूल्याङ्कनम् आकलनं कुर्वन्ति, विश्लेषणं कुर्वन्ति। तो अस्माकम् आधुनिकसंस्कृतसाहित्ये तादृशी परम्परा प्रायशः नैव विकसिता। अत एव अत्र किं कारणमस्ति? एतादृशी समालोचना किमर्थं संस्कृतजगति न भवति? सर्वे केवलं प्रशंसनं कुर्वन्तः भवन्ति। अत्र इयमपि जटिला परिस्थितिर्वर्तते। संस्कृत पण्डितेषु प्राध्यापकेषु वा प्रशस्तिपरकता बहुशः भवति, मुग्धताया भावः भवति, अहोकारपुरस्सरं ते श्लाघमानाः भवन्ति। किन्तु निरक्षीरविवेकपुरस्सरं गुणदोषविवेचनपुरस्सरं विस्तरेण रचनाया विश्लेषणं करणीयम् इति दायित्वं ते नैव निर्वहन्ति। यत् अन्येषां ये पुरातनकवयः सन्ति तेषां रचनानां विश्लेषणं कुर्वन्ति, तेषां रचनानां गुणदोषनिरूपणं कुर्वन्ति। किन्तु आधुनिकसाहित्ये यत्किमपि लिख्यते तत्र शिरोधुनन पुरस्सरं केवलं प्रशंसां कुर्वन्ति इति एतादृशी प्रवृत्तिः अस्माकम् आधुनिकसंस्कृतसाहित्यसमाजे विकसिता। तत्र विश्लेषणात्मकबुद्धिः नैव विकासं प्राप्तवती इत्येव वक्तुं शक्यते। इदानीम् आधुनिकसंस्कृतकवितायां गज़ल् छन्दसः इदानीं प्रयोगः, पुनः हैकू, सोनेट् इत्यादयः बह्व्यः नूतनाः विधाः आरब्धाः। किम् एतासु विधासु विरच्यमानस्य साहित्यस्य विषये भवताम् अभिप्रायः कीदृशः अस्ति? केचन तु अत्यन्तं प्रावीण्येन तां विधाम् अङ्गीकृतवन्तः सन्ति एव। यथा गजलविधासु आचार्य बचुलाल अवस्थी महोदयानां प्रतानिनी इति यः सङ्ग्रहः अस्ति, एवं अभिराज राजेन्द्र मिश्रवर्याणाम् एवं बहूनाम् अस्ति। हैकू हर्षदेव माधव प्रभृति कवीनां यदस्ति तत् स्पृहणीयम् अस्ति एव। तथापि यादृशं विपुलं साहित्यम् इदानीं हैकू मध्ये गजल् मध्ये रच्यमानम् अस्ति, तद्विषये भवतां कः अभिप्रायः? तत्र इत्युक्ते युवकविना यदा एताः विधाः स्वीक्रियन्ते तदा तेन लेखनात् पूर्वं कीदृशी सज्जता करणीया इति तेषां कृते कश्चन सन्देशः। उचितः प्रश्नः वर्तते। गजलकाव्यविषये तु भवद्भिः साधु उक्तं यत् केचन प्रौढाः कवयः सन्ति, तेषां गजलगीतयः अत्यन्तमेव उत्कृष्टाः सन्ति। भट्टमथुरानाथशास्त्रिणा बहूनि गजलकाव्यानि प्रणीतानि। तेन वस्तुतः संस्कृते यथा प्रौढिनिर्वाहपुरस्सरं गजलकाव्यप्रणयनं सम्भाव्यते तथा पारसीकभाषां विहाय अन्यासु भाषासु प्रायशः न सम्भाव्यते। यतोहि संस्कृतस्य या संरचना वर्तते संस्कृतभाषायाः सा पारसीकभाषायाः नेदीयसी वर्तते। अत एव तादृशं संविधानं गजल्गीतिषु यत् संविधानं भवति, यत् छान्दसं संविधानं भवति, गजल्गीतिषु यानि छन्दांसि उपादीयन्ते तादृशान्येव छन्दांसि संस्कृतेपि वर्तन्ते इति कृत्वा संस्कृते गजल्गीतीनां सम्यक् निर्वाहः सारल्येन कर्तुं शक्यते इति उत्कृष्टाः गजल्गीतयः बहुभिः कविभिः संस्कृते लिखिताः। भट्टमथुरानाथ शास्त्रिभिः, आचार्यवर्यैः, बच्चुलाल अवस्थिभिः, अभिराज राजेन्द्र मिश्रवर्यैः, हर्षदेव माधवेन तु सर्वथा नवीनदृष्ट्या किञ्चित् नवीनसंविधानेनापि गजल्गीतयः प्रणीताः। तस्य किञ्चित् प्रतिभा स्फूर्ता प्रतिभा वर्तते। तो नवीनान् प्रयोगान् करोति किन्तु परम्परामपि क्वचित् रक्षति इति तत्र दृश्यते। नवीनैः कविभिः गजलगीतयः प्रणीताः, तत्र तादृशी गहना भावबोधसम्मिलिता दृष्टिर्नास्ति। गजलगीते संविधानस्यापि तथा कुशलः निर्वाहः न वर्तते इति काचन न्यूनता प्रतीयते। किन्तु हाइकू काव्यविषये तु चिन्त्या प्रश्नः वर्तते। यतोहि हाइकू काव्यविधा जापान देशस्य विधा वर्तते। इयं विधा जापान देशे बौद्धधर्मदर्शनस्य जैन सम्प्रदायः वर्तते।
तत्र विकासं प्राप्तवती। तत्र अत्यन्तमेव गहना आध्यात्मिक्या अनुभूतया द्वित्रेषु सप्तदशाक्षर समन्विते वाक्यगुम्फे आनीयन्ते इति तत्र विशेषः वर्तते। तो अत्यन्तमेव जटिलभावबोधसहितं साङ्केतिकं प्रतीक प्रयोगपुरस्सरं तत् काव्यं प्रणीयते। बहुभिः कविभिः एतत् चिन्तितं यत् केवलं सप्तदश अक्षरसमन्वितं किमपि पङ्क्तित्रयात्मकम् अस्माभिः यत्किमपि लिख्यते, नेतारः किं कुर्वन्ति, नेतारः बुक्कन्ति, एतत् किमपि लिखितं तदेव हाइकु जातम् इति ते चिन्तयन्ति। किन्तु एतत्तु न हाइकु काव्यस्य यत् वैशिष्ट्यं वर्तते, आन्तरिकं वैशिष्ट्यं वर्तते, तत्तु न संरक्ष्यते। तो बाह्य रचना घटाटोपः केवलं यदि रक्ष्यते, विधाया यद् आन्तरिकं संविधानं वर्तते तद् यदि न रक्ष्यते तर्हि तत्तु श्लाघ्यं न भवति इत्येव मया। तो हाइकु काव्य नाम्ना सर्वाणि काव्यानि तथा मनोहारिण्यपि न सन्ति। हाइकु काव्येषु यद् अत्यन्तमेव ये अत्यन्तमेव सूक्ष्मसङ्केताः भवन्ति ते तत्र नैव दृश्यन्ते। ध्वनिकाव्यस्यैव उत्कृष्टं किमपि रूपं हाइकु काव्यं भवति, तत्र अन्तर्ध्वनयः अस्माभिः अनुभूयन्ते इति हाइकु काव्यस्य वैशिष्ट्यं स्यात्। हर्षदेवमाधवस्य नवीनं यत् पुस्तकम् आगतं तत्र तेन विस्तरेण हाइकु काव्यशास्त्रं विशदीकृतम् और कथं तस्य प्रणयनं भवति, के विशेषाः तत्र भवन्ति, तस्य काव्यशास्त्रमेव तेन विस्तरेण लिखितम्। अन्यैः अपि समीक्षकैः तत्र लेखा प्रदत्ता। यद् अस्माभिः पूर्वं चर्चितं यत् समीक्षा तथा न भवति, तत्र अयं प्रयासः अस्माभिः दृश्यते यद् हर्षदेवमाधवम् अधिकृत्य हर्षदेवमाधवेनैव प्रयासः कृतः यद् अन्ये तस्य काव्यम् अधिकृत्य विश्लेषणात्मकान् लेखान् लिखेयुः, विश्लेषणं भवेत्, विवेचनं भवेत् इति कश्चन प्रयासः तत्र जातः। तेन हाइकु काव्यस्य विवेचनं तथा तत्र तेन स्वयं कृतम्, अन्यैश्च कारितं। तद् अवगत्य नवीनाः किञ्चित् कवयः पुनः प्रवृत्ताः स्युः हाइकु काव्यनिर्माणे, हाइकु काव्यस्य वैशिष्ट्यं ते रक्षन्तु। तर्हि एवमपि विधा निराकरणीया न वर्तते, वैदेशिकी विधा वर्तते। अतएव किमर्थम् अस्माभिः उपादेया इति तु नैव चिन्त्यं। यतोहि यथा गज़ल् काव्यं संस्कृते संश्लिष्टं तथैव सोनेट् काव्यमपि संस्कृते अत्यन्तमेव चारुतया कैश्चित् प्रणीयते। वीरेन्द्रकुमार भट्टाचार्यस्य सोनेट् काव्यानि मनोहारीणि सन्ति। संस्कृतछन्दस्सु तेन सोनेट् रचना कृता, मयापि सोनेट् छन्दांसि कानिचित् प्रणीतानि। तो वैदेशिकी विधा वर्तते, अतएव अस्माभिः न आदेया इत्यपि चिन्तनम् उचितं नास्ति। यतोहि संस्कृतस्य विकासः कथं भवति यदि केवलं पारम्परिकविधा एव यदि वयं स्वीकुर्मः, नवीना विधा यदि निराकुर्मः। अत एव एतासां विधानां सङ्ग्रहणं भवतु, आदानं भवतु, किन्तु तासां यद् वैशिष्ट्यं वर्तते तद् विज्ञाय रचनाप्रवृत्तिर्भवेत् इत्येव कथनीयम्। अन्य भाषा साहित्येषु सर्वत्र गद्ययुगस्य व्याप्तिः अस्ति। संस्कृतभाषा साहित्यम् इदानीमपि प्रायः अधिकांशसाहित्यं पद्यात्मकमेव रच्यमानम् अस्ति। पुनश्च विषयदृष्ट्या अपि किं संस्कृतकवितायाः विषयाः समसामयिकाः सन्ति वा इत्यपि बाह्याः आक्षिपन्ति। किमत्र समाधानं वक्तव्यम्? समाधानं किं क्रियेत? वस्तुस्थितिर्वर्तते यत् संस्कृतरचनाकारैः ये विषयाः प्रायशः उपादीयन्ते, यादृश्या रचना लिख्यन्ते। मम एतत् कथनं वर्तते यद् काव्यं यादृशं काव्यं प्रणीयते तस्य यदि अन्यस्यां भाषायाम् अनुवादः क्रियेत तर्हि कदाचित् उपहासास्पदं तद् भवेत्। यत् इदं किं लिखितम्, अत्र किं वर्तते इति अन्यासां भाषाणां ये विशेषज्ञाः वा विज्ञाः साहित्यकाराः वा स्युः ते कदाचित् आक्षेपं कुर्युः इति सम्भाव्यते। अतः इयं तु वस्तुस्थितिर्वर्तते यद् पुरातनान् विषयान् आदाय पृष्ठपेषणं विधाय पारम्परिकी रचना प्रायशः विधीयते इति। किन्तु केचन रचनाकाराः नवीनम् उपक्रमन्ते, तेषां साहित्ये नवीनता अपि भवति इति उभयथापि स्थितिः संस्कृते वर्तते। तत्र भवद्भिः स्वकीयलक्षणग्रन्थे उक्तं काव्यं लोकानुकीर्तनम् इति।
तत्र मुक्तिः काव्यस्य प्रयोजनं, मुक्तये काव्यं कल्पितं, यद्यपि एषा पारम्परिकी अवधारणा एव अस्ति, तथापि तत्रैव छायाप्रभृति नूतन अलङ्काराणां स्वीकारे किं पाश्चात्यकाव्यशास्त्रस्यापि तत्र प्रभावः अस्ति वा? सर्वथा पाश्चात्यकाव्यशास्त्रमवलम्ब्यैव परिकल्पना छायाद्यलङ्काराणां वेता इति तु न वक्तुं शक्यते। यतोहि छायालङ्कारः भोजराजेन प्रतिपादितः। छाया भवन्ति काव्ये, तत्र विवेचनमपि तेन कृतम्। अस्माभिः विस्मृतं तु केचन विस्मृतप्रायाः संस्कृतकाव्यशास्त्रस्य विशेषाः विषयाः वा मया पुनरुद्घाटिता पुनराविष्कृता इत्यपि वक्तुं शक्यते। यथा अलङ्कारप्रस्थानं, तो अलङ्कारप्रस्थानं ध्वनिवादिभिः अत्यन्तमेव सङ्कोचितं। तो तत्र ये अलङ्कारवादिनः आचार्याः सन्ति वामनाद्याः, तेषां तु अयम् अभिप्रायः न वर्तते यत् केवलं कटककुण्डलादिवत् अलङ्काराः भवन्ति। अलङ्कारास्तु तत्र काव्यस्य यत् आन्तरिकं तत्त्वं तादृशमेव तत्त्वम् अलङ्कारतत्त्वं वर्तते इति ते आमनन्ति। तु सौन्दर्यम् अलङ्कारः इति वामनः कथयति। काव्यस्य यत् समग्रं सौन्दर्यं तदेव अलङ्कारभूतं भवति। तद् अलङ्कारसम्प्रदायस्य पुनराविष्कारः अभिनवकाव्य अलङ्कारसूत्रे कृतः, अथवा आचार्यैर्वर्यैः रिवाप्रसादद्विवेदिभिरपि काव्य अलङ्कारकारिकायां कृतः इति अस्माभिः वक्तुं शक्यते। तथैव केचन अलङ्काराः प्राचीनैः प्रतिपादिताः। तिरस्कारः इति अलङ्कारः पण्डितराज जगन्नाथेन प्रतिपादितः। विषादनम् इति अलङ्कारः जयदेवेन चन्द्रालोके प्रतिपादितः। एते अलङ्काराः भवन्ति। तो अत्र भाविकालङ्कारे समग्रोऽपि ध्वनिसम्प्रदायः विश्राम्यति। उदात्तालङ्कारे यद् उदात्ततत्त्वं लॉन्जैनस् महोदयस्य वर्तते तद् विश्राम्यति। छायालङ्कारे T.S. एलियट् वर्येण प्राचीनानां रचनानां छाया नवीने साहित्ये कथं प्रतिफलन्ति इति विवेचनं कृतं, किन्तु तादृशं विवेचनम् अस्माकम् आचार्यैरपि कृतम्, आनन्दवर्धनेनापि कृतं। संवादाः कथं भवन्ति, पुरातनस्य कवेः नवीनस्य कवेश्च संवादः कथं भवति, संवादासु भवन्त्येव बाहुल्येन सचेतसां। तो एकेन कविना पुरातनात् कवेः गृहीतम् इति न मन्तव्यं, यतोहि एतादृशः संवादः तु छाया प्रतिफलति संवादः भवति इति एतादृशः अभिप्रायस्तु अस्माकम् आचार्याणामपि वर्तते, एलियट् महोदयस्यापि वर्तते। तो मया सर्वम् एलियट् महोदयात् गृहीत्वा छायालङ्कारविवेचनं कृतम् इति तु वक्तुं न शक्यते। आनन्दवर्धनादपि मया प्रेरणा गृहीता, राजशेखरात् गृहीता, भोजात् गृहीता इति वक्तुं शक्यते। तो परम्परया अहं विच्छिन्नो नास्मि इति वक्तुं शक्यते। किन्तु पाश्चात्यैर्यदि किमपि उक्तं तदपि मया विचारितम् इत्येव वक्तुम् उचितं स्यात्। इदानीम् अद्यत्वे मम्मटाचार्य कुन्तकाचार्य सदृशाः कठोरसमालोचकाः न सन्ति प्रायः। इदानीं किं तां परम्परां पुनः वयं कथम् आनेतुं शक्नुयामः? तदर्थं किं कर्तव्यं? तत्कृते ये युवानः सन्ति ते सन्नाहं कुर्वन्तु, भवादृशाः युवानः आचार्याः सन्नाहं कुर्वन्तु। यद् आधुनिकसाहित्यस्यापि समीक्षां ते तथा कुर्वन्तु। मम साहित्ये, मम महाकाव्यद्वये, मम कथासु यत्किमपि न्यूनता वर्तते तद्यदि ते उद्घाटयन्ति, तथा मम कृते तु अत्यन्तमेव सौभाग्यकरं तत् स्यात्। यतोहि यादृशी यथा यथा समीक्षा भवति तथा तथा साहित्यस्य समुन्नतिर्भवति। तो शास्त्रं च कविकर्म च एतयोः तत्र युगपदे एव समुन्नतिर्भवति। एकस्य ह्रासे सति अन्यस्यापि ह्रासः स्यात्। तो अस्माकं समकालिकसंस्कृतसाहित्यस्य तादृशी उज्ज्वलता, तादृशी तत्र उत्कृष्टता किमर्थं न वर्तते? यतोहि संस्कृते समकालिकं काव्यशास्त्रं तथा तादृशं नैव विकासं प्राप। कैश्चित् प्रयतितम्। आचार्यवर्यैः रेवाप्रसादद्विवेदिभिः काव्यशास्त्रग्रन्थः प्रणीतः, मया प्रणीतः, अविराजराजेन्द्रमिश्रेण प्रणीतः, किन्तु तत्तु मम्मटस्य काव्यप्रकाशवत् प्रकरणग्रन्थः प्रायशः वर्तते। हर्षदेवमाधवेन तत्र नवीनः काव्यशास्त्रग्रन्थः प्रणीतः, किन्तु एतेषां ग्रन्थानां तथा स्वीकृतिः तथा प्रचारोऽपि न जातः। प्रायशः इयं भावना वर्तते यत् संस्कृते नवीनस्य काव्यशास्त्रस्य काव्यप्रकाश एव अलम् अस्माकं कृते, किन्तु एषा भावना इदानीं परित्याज्या वर्तते। नवीनकाव्यशास्त्रग्रन्थानामपि प्रचारः स्यात्। अन्ये च काव्यशास्त्रग्रन्थाः नवीनाः प्रणीताः स्युः,
तेन काव्यशास्त्रकाव्ययोः यः पारस्परिकः सम्बन्धः तेन उभयोरपि सम्भूय समुत्थानं स्यात्। आचार्याः, सरलं प्रवाहपूर्णं गद्यसाहित्यम् अद्यतनयुगस्य आवश्यकता अस्ति। इदानीं गद्यसाहित्यम् अधिकाधिकं यथा स्यात् तथा किम् अस्माभिः प्रयतनीयं, कथम् इत्युक्ते गद्यसाहित्यं किमर्थं संस्कृतभाषायाम् अधिकं न आगच्छति? यतोहि संस्कृतभाषाया यादृशी परम्परा, यादृशी रचना प्रवृत्तिर्वर्तते, संस्कृतभाषायां पारम्परिकी या रचना प्रवृत्तिर्वर्तते, तत्र पद्यरचनायां सौकर्यं प्रतीयते। अयं ममापि अनुभवः वर्तते। यद् कश्चन काङ्क्षति यद् मत्कृते प्रस्तावना लेखनीया, अहं कीदृशीं प्रस्तावनां लिखामि? गद्ये तु काठिन्यं भवति, यतोहि गद्ये विचाराः तत्र गुम्फनीयाः। पद्ये यत्किमपि विरच्येत तद् लिखित्वा शीघ्रतया प्रेषयितुं शक्यते इति सौकर्यं तत्र भवति। तत्र अत एव उक्तं गद्यं कवीनां निकषं वदन्ति, यतोहि गद्ये विचारः वर्तते वा न, विचाराणां गहनता वर्तते वा न वा। तत्र रचनाया चमत्कारः, लयः, छन्दोविधानम् इति तत्र सहायकं न भवति। विचारेण अस्माकं सामुख्यं साक्षात् भवति, अत एव समावयः भवति गद्यलेखने अधिकतरं भवति। एनं समावयम् अस्माकं ये रचनाकाराः सन्ति ते सदैव नैव स्वीकुर्वन्ति। एतदेव कारणं वर्तते यद् गद्ये तथा रचनाः, पुष्कलाः रचनाः नैव आयान्ति। किन्तु केचन महनीयाः गद्यकाराः अस्मिन् युगे प्रादुर्भूताः। मथुरानाथशास्त्रीवर्याः आसन्, अप्पाशास्त्री राशिवडेकरः। तस्य गद्यम् अत्यन्तमेव रमणीयं वर्तते, प्रसादरम्योजस्वी वर्तते, सरलं वर्तते इति एतादृशं गद्यं लेखनीयम् अस्माभिः। तु गद्ये चमत्कारस्य प्रदर्शनभावना त्याज्या, विचारस्य अथवा भावस्य गहनता तत्र भवेत् इति एतादृशः प्रयत्नः करणीयः। तेन गद्यस्य विकासः अपि सर्वथा विकासः न जाता इति तु वक्तुं न शक्यते। गद्यस्य परम्परा आधुनिकसाहित्ये संस्कृते वर्तते, किन्तु समधिकतरम् अस्माकं ये युवानः सन्ति, कवयः सन्ति, रचनाकाराः सन्ति, ते गद्ये प्रवर्तेरन् इति तैः चिन्तनीयं। मया मुहुर्मुहुः कथ्यते यद् श्लोकरचनां मा कुर्वन्तु, गद्ये लिखन्तु अथवा अनुवादान् कुर्वन्तु। वैदेशिकसाहित्यस्य, भारतीयसाहित्यस्य वा गद्ये अनुवादान् कुर्वन्तु, तस्य आवश्यकता अधिकतरं वर्तते। किन्तु सौकर्यं प्रतीयते, सौकर्यस्य कारणात् पद्ये रचना। अनुवादाः अपि सन्ति चेत् संस्कृततः अन्यभाषासु बहुविधानि अनुवादकार्याणि कृतानि, किन्तु अन्यभाषाभ्यः उत्तमं साहित्यं मम संस्कृतभाषायाम् आगच्छेत् इति एषा भावना न विकसिता। तस्य आवश्यकता महती वर्तते। यद् अन्यासां भाषाणाम् उत्कृष्टसाहित्यं संस्कृते अनूद्य प्रकाशनीयं। मत्कृतेपि उपकारकं जातम्। अहं कन्नडभाषायां मूलसाहित्यं पठितुं नैव शक्नोमि, किन्तु बेहरप्पा महोदयस्य उपन्यासाः संस्कृते अनुवादे प्राप्यन्ते, तान् पठामि, तेन मम उपकारः भवति। शरच्चन्द्रस्य बङ्ग्ला साहित्यम् अहं पठितुं नैव शक्नोमि, किन्तु केनचित् शरच्चन्द्रस्य उपन्यासः संस्कृते अनुदितः। हिन्दीभाषायां मया न प्राप्तः, संस्कृते अनुवादः प्राप्तः, स मया पठितः। अत एव आवश्यकता अनुभूयते। संस्कृतं समग्रस्य भारतीयसाहित्यस्य कृते एकं मञ्चं भवितुमर्हति, यत् समग्रं भारतीयसाहित्यम् अनूद्य संस्कृते आगच्छेत्, तेन भारतीयसाहित्यस्यापि एकात्म्यं साधयितुं शक्यते। एतादृशः प्रयत्नः अस्माभिः अवश्यमेव करणीयः। तेन भारतस्य वस्तुतः या भारतीयता वर्तते सापि रक्षणीया स्यात्।